स्थानस्य लक्षणमुक्तं देशसामान्यं समानदेशवत्वं योः पदार्थयोः देशः समानश्चेत् एकश्चेत् तदेव स्थानम् इति उच्यते। एकस्मिन् स्थाने पदार्थद्वयं भवति चेत् स्थानम् इति लक्षणं स्थानं भवति। नाम यत्र अङ्गं भवति अथवा यत्र प्रधानः भवति तत् पार्श्वे तस्मिन्नेव स्थाने अङ्गं भवति चेत् तत्र स्थानम् इति। पूर्वम् एकं लक्षणं दत्तं किम्? अन्यतराकाङ्क्षा। अन्यतराकाङ्क्षा स्थानम् इति लक्षणं दत्तम्। इदानीं लक्षणं दीयते देशसामान्यं स्थानं समानदेशवत्वं खलु। यतः एकस्मिन् स्थाने पदार्थद्वयम् अस्ति चेत् तयोर्मध्ये सम्बन्धः ज्ञायते। एकस्यां कक्षायां द्वाभ्याम् उपविष्टम् इत्युक्ते तयोः सम्बन्धः ज्ञायते। मित्रभावः अथवा बस् मध्ये वा यत्र कुत्रापि मार्गे वा द्वाभ्यां गम्यते मिलित्वा इत्युक्ते तयोर्मध्ये सम्बन्धः अस्ति इत्यर्थः। एकस्मिन् काले एकस्मिन् समये एकस्मिन् प्रदेशे द्वाभ्याम् एकत्र स्थितिः तस्य नाम किं? देशसामान्यं समानदेशवत्वं देशसामान्यं समता साम्यं समभावः एतदेव स्थानं भवति। नाम सुलभेन ज्ञातुं शक्यते एकत्र अवस्थितिः एकत्र अवस्थानं द्वयोः अथवा द्व्यधिकपदार्थानाम् एकत्र स्थितिः स्थानम् इति नाम। किं तस्य आदौ विभागः प्रदर्श्यते किमिति? तच्च द्विविधं। तच्च नाम तत् च तच्च तत् तत् नाम किं? स्थानं। स्थानं द्विविधं। द्विविधं नाम द्विप्रकारकं प्रकारद्वयम् अस्ति। स्थानस्य प्रकारद्वयम् अस्ति। किमिति? पाठसादेशम् अनुष्ठानसादेशम् एवं विभागद्वयम् अस्ति खलु। त्वं लक्षणमुक्तं देशसामान्यं स्थानमिति, अनन्तरं विभागः कृतः। पूर्वमपि लक्षणम् एतादृशं दृष्टं किम्? अन्यतराकाङ्क्षा इति पूर्वमागतम्। उभयाकाङ्क्षा प्रकरणम् अन्यतराकाङ्क्षा स्थानम् तदग्रे उच्यते देशसामान्यं स्थानमिति। एतदपि लक्षणं खलु देशसामान्यम्। अनन्तरम् अग्रे उच्यते क्रमः इति। क्रमः इत्यपि स्थानस्य अन्यत् लक्षणं। द्वितीयं लक्षणं क्रमः। क्रमेण केचन पदार्थाः भवन्ति चेत् तेषु सम्बन्धः ज्ञायते। कृतं वा? अनन्तरं किं? विभागः अग्रे प्रदर्श्यते। पाठसादेशम् अनुष्ठानसादेशम् इति स्थानं द्विविधं। पाठसादेशं पुनः द्विविधं। यथासङ्ख्यपाठः सन्निधिपाठः। यथासङ्ख्यपाठः सन्निधिपाठः इति पुनः पाठसादेशं द्विविधं। तर्हि आहत्य स्थानस्य कति प्रकाराः सन्ति? चत्वारः वा? सम्यक् उच्यताम्। मीमांसा इत्युक्ते किं? मीमांसा इति पदस्य अर्थः कः? मन्तुम् इच्छा वा? मन्तुं नाम मननं कर्तुं। अनन्तरं मीमांसा पूजितविचारः विचारः। तर्हि मीमांसा नाम विचारशास्त्रं। तर्हि अस्माभिः किं? वयं सर्वे इदानीं मीमांसकाः। तर्हि अस्माभिः किं कर्तव्यं? विचारः कर्तव्यः। एवमस्ति वा एवमस्ति वा खलु। तर्हि कति प्रकाराः सन्ति स्थानस्य? तया उक्तं प्रकारचतुष्टयम्। एकस्यैव विभागद्वयं खलु। तर्हि यथासङ्ख्यपाठः सन्निधिपाठः इति उच्यमाने किं स्वीकर्तव्यं? पाठसादृश्यमेव। पाठसादृश्यस्य अतिरिक्ततया ग्रहणं न कर्तव्यं खलु। पार्थक्येन ग्रहणं न कर्तव्यं। यतोहि पाठसादृश्यस्य विभागः भवति यथासङ्ख्यपाठः सन्निधिपाठः इति। तर्हि आहत्य प्रकारत्रयं जातं खलु। एतद्वयम् अनन्तरम् अनुष्ठानसादृश्यम् इति। यथासङ्ख्यपाठः सन्निधिपाठः अनुष्ठानसादृश्यम् इति आहत्य प्रकारत्रयं जातम्।
एतत् त्रयं निरूप्यते चेत् स्थानस्य निरूपणं भवति। अवगतं वा? केन उच्यते? कति प्रकाराः सन्ति आहत्य? तया अङ्गीक्रियते नास्ति प्रकारचतुष्टयं, प्रकारत्रयं केन समाधीयते? कति प्रकाराः सन्ति? समाधानं केन दीयते? पाठसादृश्यस्यैव विभागः। यथासङ्ख्यपाठः इति अतिरिक्तो नास्ति, पाठसादृश्यम् इत्युक्ते अतिरिक्तो नास्ति। अनन्तरं सन्निधिपाठः इत्युक्ते अतिरिक्तः नास्ति, पाठसादृश्यम् इत्युक्ते अतिरिक्तो खलु, तस्यैव विभागः। अवगतं वा? यथासङ्ख्यपाठः इत्युक्तेपि पाठसादृश्यमेव भवति, पाठसादृश्यस्यैव विभागः। सन्निधिपाठः इत्युक्तेपि पाठसादृश्यमेव भवति। तर्हि पुनः द्विवारं पाठसादृश्यस्य ग्रहणं नापेक्षितं। तर्हि किं जातं? पाठसादृश्यस्य त्यागः कर्तव्यः। यदि पाठसादृश्यं गृह्यते तर्हि यथासङ्ख्यपाठसन्निधिपाठयोः त्यागः। एतयोः ग्रहणं यदि क्रियते तर्हि पाठसादृश्यस्य त्यागः कर्तव्यः। द्वयोर्मध्ये एकं ग्राह्यं। पूर्वमपि उक्तं खलु, किं राजसूयेन स्वराज्यकामो यजेते आकाङ्क्षा एकदा एव भवति, प्रातिस्विकरूपेण भवति, नो चेत् राजसूयत्वेन भवति। तद्वदेव अत्रापि एकवारं ग्राह्यं खलु, द्विवारं न ग्राह्यं। तर्हि प्रकारत्रयं, प्रकारत्रयस्य स्थानं निरूपितं भवति, तदेव कार्यं क्रियते अग्रे। आदौ किं श्लोकरूपेण लक्षणं कथ्यते। तत्र क्रमो द्विधैवेष्टो देशसामान्यलक्षणः पाठानुष्ठानसादेश्यात् विनियोगस्य कारणम्। तत्र क्रमः, तत्र नाम कुत्र? स्थाने क्रमः इति वा? स्थानस्यैव नाम क्रमः, पूर्वं दर्शितं। स्थानस्यैव नाम क्रमः इति। स्थाने क्रमः इति व्यवहारो नास्ति, स्थानमेव क्रमः। तर्हि किं वक्तव्यं? तत्र नाम अङ्गताबोधकप्रमाणेषु स्थानं नाम क्रमः नाम स्थानं, क्रमः नाम अथवा स्थानं नाम किम् इत्युक्ते क्रमस्य विशेषणं किञ्चित् दत्तं। दाशरथी रामः इति उच्यते खलु, दाशरथिः रामः। तर्हि किं रामस्य विशेषणं? कृष्णपुस्तकं। कृष्णत्वं किं? पुस्तकस्य विशेषणं भवति। तद्वदेव पूर्वं विशेषणं दत्तं। देशसामान्यलक्षणः क्रमः। क्रमस्य लक्षणं किं? देशसामान्यं। देशसामान्यलक्षणः नाम देशसामान्यलक्षणकः। देशसामान्यमेव लक्षणं यस्य, यस्य सः, सः क्रमः खलु। तर्हि क्रमस्य लक्षणं किं? देशसामान्यम् इति लक्षणं दत्तं। देशसामान्यलक्षणः यः क्रमः, पुनः सः कीदृशः? विनियोगस्य कारणं। विनियोगो नाम बहुधा उक्तम्, अङ्गत्वेन अन्वयः वा अङ्गाङ्गीभावसम्बन्धः। तर्हि किं? विनियोगस्य कारणीभूतः देशसामान्यलक्षणकः क्रमः पाठानुष्ठानसादेश्यात् विविधः इष्टः खलु। विविधः विप्रकारकः, प्रकारद्वयमस्ति। कथं? पाठसादेश्यं, अनुष्ठानसादेश्यं। प्राधान्येन यत् प्रकारद्वयमस्ति तस्य निरूपणं श्लोके कृतम्। नाम विनियोजकं प्रमाणं भवति, अङ्गाङ्गीभावबोधकं प्रमाणं भवति। क्रमः इति अङ्गाङ्गीभावबोधकं लक्षणम्, एकं प्रमाणं जातम्। तस्य लक्षणं किं? देशसामान्यं। तस्य विभागद्वयं, लक्षणमुक्तं, विशेषणमुक्तम्, अनन्तरं विभागः उक्तः। एतत्त्रयम् अनेन श्लोकेन कृतम्। अग्रे स्थानं क्रमः च अनर्थान्तरम्। स्थानं क्रमश्च इति अनर्थान्तरम्। अर्थान्तरं नाम अन्यः अर्थः, अर्थान्तरं तत्र मीनिङ्ग् किनि। అనర్థాంతరం నామ వేరే అర్థం కాదు. వేరే అర్థం కాదు అంటే అదే అర్థం. క్రమము అంటే స్థానమే అని. క్రమం అంటే వేరే కాదు, స్థాన ప్రమాణమే అవుతుంది.
स्थानम् इति क्रमस्यैव अन्यत् नाम पर्यायपदम्। अनन्तरं विभागः पाठसादृश्यमपि द्विविधम्। कथं यथासङ्ख्यपाठः सन्निधिपाठः। आदौ उदाहरणं दीयते यथासङ्ख्यपाठस्य। यथासङ्ख्यपाठः इत्युक्ते कः अर्थः? यथासङ्ख्यपाठः समसङ्ख्याकः पाठः। यथासङ्ख्यपाठः समसङ्ख्याकः पाठः खलु। कुत्र अस्ति? यागद्वयमस्ति, ऐन्द्राग्नयागः वैश्वानरयागः इति प्रधानयागद्वयम्। यागद्वयस्य विधायकं वाक्यं किम्? ऐन्द्राग्नम् एकादशकपालं निर्वपेत्। एकेन वाक्येन एकः यागः वेतः। तदन्येन वाक्येन वैश्वानरं द्वादशकपालं निर्वपेत् इत्यनेन वैश्वानरयागः वेतः। यागद्वयं कथं वेदं? क्रमेण वेदं खलु। प्रथमम् ऐन्द्राग्नयागः, द्वितीयस्थाने वैश्वानरयागः, प्रथमस्थाने ऐन्द्राग्नयागः, द्वितीयस्थाने वैश्वानरयागः। अनन्तरं क्रमेण किमस्ति? याज्ञानुवाक्या मन्त्रः पठितः। यागस्य अनुष्ठानार्थं यः प्रधानः मन्त्रः भवति तद् याज्ञानुवाक्या इति उच्यते। याज्ञानुवाक्या मन्त्रद्वयमस्ति, त्रयं नास्ति, अथवा एकः मन्त्रः नास्ति, मन्त्रद्वयमस्ति। प्रधानद्वयं विहितम्, अनन्तरम् अङ्गद्वयमस्ति। मन्त्रः अङ्गं बहुत्र उक्तं खलु। कुत्र दृष्टं मन्त्रः अङ्गमिति? कुत्रापि दृष्टं वा? पूर्वमागतं वा उदाहरणेषु? मन्त्रः अङ्गं भवति। ऐन्द्रिया गार्हपत्यम् उपतिष्ठते इति रुक् किं भवति? अङ्गं वा? ऐन्द्री मन्त्रः अङ्गं भवति वा? भवति वा न वा? बर्हिर्देवसदनं दामि मन्त्रः अङ्गं भवति वा न वा? मन्त्रः अङ्गं भवति वा न वा? मन्त्रः अङ्गं भवति। मन्त्रः अङ्गं, मन्त्रस्य अङ्गत्वम्। अतः मया अयं क्रमः दर्शितः। मन्त्रस्य अङ्गत्वम् इति, मन्त्रस्य लवनाङ्गत्वं। तदा कष्टं भवति। दिनद्वयानन्तरं अङ्गं किम् अङ्गी इति न ज्ञायते। अतः किं कर्तव्यं? परिवर्तनीयं। मन्त्रस्य अङ्गत्वम् इति कर्तव्यं। मन्त्रः सम्प्रति अन्यं प्रति, बर्हिर्लवनं प्रति मन्त्रः अङ्गं वक्तव्यम्। इति मन्त्रस्य अङ्गत्वम्। इतोपि अन्यत् उदाहरणमस्ति किम्? इतोपि अन्यत् उदाहरणमस्ति, नास्ति वा? नास्ति। मन्त्रस्य अङ्गत्वे उदाहरणं। मन्त्रः अङ्गं भवति। उदाहरणं किम्? बर्हिर्देवसदनं दामि इति जातम्। इत्यश्वाविदानीमादत्ते इत्यस्य वा? अस्ति सम्पूर्णम्। इमाम् अगृह्णन् प्रशनां तस्य अश्वाविदानीमादत्ते। अश्वाविदानीमादत्ते इमाम् अगृह्णन् इति किमस्ति? मन्त्रः। एवं बहुत्र मन्त्रः अङ्गं भवति खलु। एवमपि अयम् इदं मन्त्रद्वयम् अङ्गम्। अयं मन्त्रः अङ्गं। कः मन्त्रः? इन्द्राग्निरोचनादिवः इति मन्त्रः। अनन्तरं वैश्वानरो अजीजनत् इति अपरः मन्त्रः। मन्त्रः अङ्गम् इति पूर्वं ज्ञातम्, अत्रापि अङ्गम्। अनेन यागः विधीयते, यागः अङ्गी खलु। यागस्य द्वे रूपे इत्युक्ते, रूपं नाम किम्? यागस्य गुणद्वयम् इत्यादिकम् उक्तं। गुणः नाम अङ्गम्, अङ्गं नाम किं? द्रव्यं देवता खलु। गुणः अङ्गं द्रव्यं देवता इत्यादिकं खलु। तर्हि अत्र किं? यागः अङ्गी, यागं प्रति अङ्गं। तर्हि यागः अङ्गी, अत्रापि यागः अङ्गी, यागः अङ्गी, मन्त्रः अङ्गम्। एतत् पूर्वमेव सिद्धं खलु। परन्तु तस्य किमङ्गम् इति न ज्ञायते खलु। मन्त्रद्वयमस्ति, प्रधानद्वयमस्ति, तस्य किमङ्गत्वं, किं प्रति अङ्गत्वम् इति न ज्ञायते। तर्हि किं कर्तव्यं? यत्किमपि प्रमाणमस्ति वा इति चिन्तनीयं। तिर्नास्ति, लिङ्गं नास्ति, इत्यादिकं किमपि नास्ति अग्रे। स्थानमस्ति वा इत्युक्ते प्रकरणम् अपि नास्ति। स्थानमस्ति वा इत्युक्ते
स्थानं भवति। किमर्थं? पार्श्वे मन्त्रद्वयमस्ति। प्रधानयागविधायकवाक्यस्य पार्श्वे एतद् मन्त्रद्वयमस्ति। पार्श्वे नाम सामीप्यं खलु, स्थानमागतं। पार्श्वे अस्ति चेत् देशसमानं, समानदेशता खलु, एकत्रैव पाठः अस्ति। प्रधानयागद्वयस्य विधायकं विधानम् अन्यत्र, तद् भिन्नस्थाने मन्त्रस्य विधानम् इति न, एकस्मिन्नेव स्थाने विधानमस्ति। यागयोः विधानमस्ति, मन्त्रस्य। तर्हि किं कर्तव्यं? तेष्वेव अङ्गाङ्गिभावः इति ज्ञायते। परन्तु कस्य किम् अङ्गत्वम् इत्युक्ते यथासङ्ख्यपाठः इति प्रमाणं सः करोति। किमिति? तत्र ऐन्द्राग्नम् 11 कपालं निर्वपेत्, वैश्वानरं 12 कपालं निर्वपेत् इत्येवं क्रमविहितेषु, क्रमविहित इष्टिषु किमस्ति? क्रमेण इष्टयः विहिताः सन्ति खलु, इतस्ततः विधानं न। क्रमेण प्रथमम् ऐन्द्राग्नयागः, द्वितीयस्थाने वैश्वानरयागः इति एवमस्ति। अनन्तरम् इन्द्राग्निरोचनादिवः इत्यादीनां याज्यानुवाक्यामन्त्राणां, याज्यानुवाक्यां मन्त्रः क्रमेण विहितः। यथासङ्ख्यं, यथासङ्ख्यं नाम समसङ्ख्याकत्वमस्ति। तत्रापि यागद्वयमस्ति, मन्त्रद्वयमस्ति। यथासङ्ख्यं प्रथमस्य प्रथमम्, इदानीं बफे स्थापितम् इति चिन्तयामः भोजनार्थं। यः प्रथमं गच्छति, प्लेट् कथं स्थाप्यते? एकस्य उपरि क्रमेण स्थाप्यते खलु। प्रथमं यः गच्छति सः अन्तिमं स्वीकरोति वा? विद्यमानं विद्यमानं स्थालिकां स्वीकरोति, उपरि विद्यमानं प्रथमस्थाने या स्थालिका अस्ति तामेव स्वीकरोति, अन्तिमे विद्यमानस्थालिकां न स्वीकरोति। किमर्थं? प्रथमस्य प्रथमम्। अनन्तरं द्वितीयः यः गच्छति सः कथं स्वीकरोति? द्वितीयं स्वीकरोति खलु, प्रथमं न स्वीकरोति, प्रथमं समाप्तं, द्वितीयम् अधोभागे अस्ति, द्वितीयमेव स्वीकरोति। प्रथमः प्रथमं गृह्णाति, द्वितीयः द्वितीयं गृह्णाति, एवमेव। अयं यागः किं करोति? अथवा मन्त्रः, मन्त्रः किं करोति? मम भाव्यं किं, साध्यं किं, यदा भवति तदा प्रथमस्थाने गृहीतमेव गृह्णाति। प्रथमस्य प्रथमं, द्वितीयस्य द्वितीयं, यथासङ्ख्यं प्रथमस्य प्रथमं, द्वितीयस्य द्वितीयं। प्रथमस्य नाम प्रथमस्य मन्त्रस्य भाव्याकाङ्क्षा यदा भवति, प्रथमस्य ग्रहणं, प्रथमयागस्य ग्रहणं। द्वितीयस्य द्वितीयं, द्वितीयस्य यदा आकाङ्क्षा भवति तदा द्वितीययागस्य ग्रहणं खलु। द्वितीयम् इत्येवं यः विनियोगः सः यथासङ्ख्यपाठः। किमर्थं? समसङ्ख्याकत्वमस्ति। यदि यागत्रयस्य विधानम् अनन्तरं मन्त्रद्वयम् इत्यादिकमस्ति चेत् न भवति, समसङ्ख्याकत्वं नास्ति। इदानीं किं? विधानद्वयमस्ति, मन्त्रद्वयमपि, अङ्गिद्वयमस्ति, अङ्गद्वयमस्ति। अतः प्रथमस्य प्रथमं सुलभमस्ति। यथासङ्ख्यपाठात् प्रथम एवमेव। किमर्थं? प्रथमपठितमन्त्रस्य हि कैमर्त्याकाङ्क्षायां प्रथमपठितः मन्त्रः कः? इन्द्राग्निरोचनादिवः इति मन्त्रः। प्रथमपठितमन्त्रस्य यदा कैमर्थ्याकाङ्क्षा भवति, कैमर्थ्याकाङ्क्षा नाम का आकाङ्क्षा? साध्याकाङ्क्षा। साध्याकाङ्क्षा यदा भवति तदा प्रथमतः विहितं कर्म एव प्रथमम् उपतिष्ठत्। प्रथमं कस्य यागस्य ज्ञानं भवति? प्रथमविहितस्य यागस्य ज्ञानं। प्रथमस्थालिका यथा गृह्यते तद्वदेव प्रथमयागस्यैव ज्ञानं भवति। अतः प्रथमं विहितं कर्म एव प्रथमम् उपतिष्ठत्। किमर्थं? समानदेशत्वं, समसङ्ख्याकत्वम्, समानदेशे पठितमस्ति, समानस्थाने एकत्र पठितमस्ति। सत्यं वा न वा? अन्यत् किमपि सैण्टिफिक् अपि अस्ति अत्र। किमर्थमित्युक्ते एतद् शास्त्रेण यदुक्तं समीचीनं वा इत्युक्ते अन्यदपि द्रष्टुं शक्यते। किम्? ऐन्द्राग्नयागस्य देवता का? ऐन्द्राग्ना खलु, इन्द्रः प्लस् अग्नि, एतद्वयं। मन्त्रोऽपि तथैव अस्ति। इन्द्रदेवता, इन्द्राग्निदेवता का खलु। इदानीं दोषो नास्ति, अस्माभिः यदुच्यमानमस्ति
तत्र दोषो नास्ति। किमर्थं देवता अपि सहकरोति। तर्हि शास्त्रे उक्तस्य विषये तथा नास्ति। द्वितीययागस्य देवता का? वैश्वानरदेवता खलु, वैश्वानरदेवता। तादृशदेवतासम्बद्धः एव मन्त्रः वैश्वानरो अजीजन खलु। तर्हि देवता अपि समाना भवति। समसङ्ख्याकत्वं स्वीकृत्य अस्माभिः अङ्गाङ्गीभावः दृष्टः। नाम बाह्य आकारं दृष्ट्वैव एतादृशम् उक्तम्। अङ्गाङ्गीभावः उक्तः, तस्थं न गणितं। तत्र विद्यमानदेवता का, द्रव्यं किं, मन्त्रः कमर्थं यागविधायकविधिः कं विधत्ते इत्यादिकं किमपि न गणितम्। अर्थस्य विचारः एव नास्ति। बहिस्ताद् अङ्गाङ्गीभावः चिन्तितः, परन्तु युक्तमेव अस्ति। तर्हि किं यथासङ्ख्यापाठः अपि समसङ्ख्याकपाठः तदपि प्रमाणं भवति। न शक्यते। इदानीं भवता स्थालिकायाः उदाहरणं दत्तं। भवता का स्थालिका स्वीक्रियते? भवत्या भोजनार्थं गम्यते का स्थालिका? किमर्थं? प्रथमं यदा गच्छति तदा प्रथमस्थालिकामेव स्वीकरोतु। लोके दृष्टं। किमर्थं द्वितीयं स्वीकरोतु? यदा मालिन्यम् अस्ति, अन्यत् किमपि प्रमाणान्तरम् अस्ति चेत् तदा द्वितीयस्य ग्रहणं खलु। तत्र परिवर्तनं कृतम् ऊहः। कुत्र ऊहः कुत्र भवति? प्रकृतिविकृतिभावः पूर्वम् अपेक्षते, अतिदेशस्य अपेक्षा अपि अस्ति। अत्र एकत्रैव पठितम् इत्युक्तं खलु। द्वयोः अवस्थितिः एकत्रैव अस्ति। अग्नेः जुष्टं निरूपयामि, सूर्याय जुष्टं निरूपयामि इत्यत्र द्वयोः मन्त्रयोः पठनम् एकत्र नास्ति। एकस्य मन्त्रस्य पठनं प्रकृतौ अस्ति, कृतौ अयं विचारः चलति, ऊहः कर्तव्यो। तर्हि स्थानं नास्ति खलु। एकत्र अवस्थितिः अपेक्षते। इदानीं किं द्वाभ्यां किम् एकत्र अवस्थितं, तयोर्मध्ये सम्बन्धः अस्ति इति ज्ञायते। कः सम्बन्धः? अनन्तरं द्वाभ्याम् एकत्र स्थितं नाम कश्चन सम्बन्धः। एकस्यां कक्षायां, मीमांसाकक्षायां, न्यायकक्षायां, व्याकरणकक्षायाम् एकत्र उपविष्टम्, एकस्यां कक्षायाम् उपविष्टं नाम द्वयोर्मध्ये सम्बन्धः अस्ति इति। नो चेत् एकत्र अवस्थानं न भवति। द्वाभ्यां गम्यते इत्युक्ते पितापुत्रभावः अथवा मित्रभावः इत्यादि कश्चन सम्बन्धः अस्ति इति। किमर्थं? द्वाभ्याम् एकत्र स्थितं, पृथक् पृथक् न गम्यते। प्रकृतिः अन्यत्र भवति खलु। इदानीं मन्त्रस्य पाठः कुत्र अस्ति इति मन्त्रस्य विधिवाक्यस्य मन्त्रपाठः यत्र अस्ति तत्रैव विधिवाक्यानां पाठोऽपि अस्ति। प्रकृतिविकृतिः इत्युक्ते अन्यत्र पाठः, अन्यत्र एकत्र अवस्था पठनं न, प्रकरणमेव भिन्नम्। अत्र प्रकरणम् एकम्। ऊहः। अतः सप्तमाध्याये किं कृतम्? अतिदेशविचारः कृतः। सप्तमाध्याये अतिदेशविचारानन्तरमेव अग्रे ऊहविचारः क्रियते। अतिदेशे सत्येव ऊहः खलु। ऊहः कदा क्रियते? अपेक्षानुसारेण क्रियते। या देवता अस्ति, यद्द्रव्यमस्ति तत् प्रकाशनीयं यदा भवति तदा एव ऊहः क्रियते। प्रकृतौ कदाचित् एवं भवति। आज्यपान इत्यादिकम् उदाहरणं दत्तं खलु। प्रकृतौ देवता सा, विकृतौ अपि सा एव देवता चेत् मन्त्रस्य परिवर्तनस्य अपेक्षा नास्ति। प्रकृतौ अग्निदेवता, विकृतौ अग्निदेवता चेत् परिवर्तनस्य अपेक्षा नास्ति। तत्र प्रकृते किं जातं? सूर्यदेवता अस्ति। अग्नेः जुष्टं निरूपयामि इति मन्त्रः खलु। हे अग्ने इति सम्बोधनं कृत्वा सूर्यस्य कृते निर्वापः कर्तुं शक्यते वा? नास्ति। लोके दृष्टम्। अग्रे गणेशः अस्ति, गणेशं दृष्ट्वा हे सुरेश आगच्छतु नास्ति खलु। अनन्तरम् अन्यस्य आह्वानं यदा क्रियते, पूर्वं हे गणेश आगच्छतु इति मया उक्तम्, अतः सुरेशं प्रत्यपि हे गणेश आगच्छतु इति नास्ति। परिवर्तनं क्रियते। आगच्छतु इति समानं, परन्तु पूर्वं गणेशः आसीत्, अनन्तरं सुरेशः आगतः। तर्हि परिवर्तनं क्रियते। गणेशस्थाने सुरेशपदनिक्षेपः।
तद्वदेव परिवर्तनीयं तद् विकृतौ। यतोहि मन्त्रस्य किं लक्षणम् उक्तम् आगतं वा? प्रयोगसमवेत अर्थस्मारकः मन्त्रः। प्रयोगसमवेत प्रयोगसम्बद्ध, प्रयोगो नाम अनुष्ठानं, यागादिक्रिया, यागादिक्रिया सम्बद्धः अर्थः मन्त्रेण प्रकाशनीयः। तर्हि अतः ऊहस्य अपेक्षा। मीमांसायां ये 12 अध्यायाः सन्ति तेषु ये विचाराः सन्ति वैज्ञानिकता अस्ति। इदानीं सर्वकारः इच्छति शास्त्रेषु वा वेदेषु वा वैज्ञानिक अंशाः के सन्ति इच्छताम् इति IKS इति इंडियन नॉलेज सिस्टम, तत्र एतत् सर्वं भवद्भिः कार्यं कर्तव्यं। वैज्ञानिक अंशाः के सन्ति, अतः क्रमेण विषयः दत्तः, सम्बन्धोऽपि उक्तः, किमर्थं पौर्वापर्यभावः इति। तर्हि किं जातं? समानदेशत्वं यथासङ्ख्यपाठस्य उदाहरणं समाप्तम्। अनन्तरम् अग्रे अनन्तरं सन्निधिपाठस्य उदाहरणं। सन्निधिः शब्दस्य कः अर्थः? सामीप्यं, समीपे पठनमस्ति। एतत् इतोपि सुलभम् अस्ति। एकः प्रधानयागः विहितः, प्रधानयागस्य पार्श्वे एकम् अङ्गं पठितमस्ति, पार्श्वे अस्ति, दूरे नास्ति। यस्मात् कारणात् पार्श्वे द्वयमस्ति, अतः तयोर्मध्ये अङ्गाङ्गीभावः ज्ञायते खलु। द्वयोरपि अङ्गित्वं नास्ति, द्वयोरपि अङ्गत्वमपि नास्ति। किमर्थं? तत्र वाक्यं दृष्ट्वा ज्ञायते एकत्र फलं निर्दिष्टमस्ति, एकत्र फलं न निर्दिष्टं। तदनुसारेण प्रधानम् इति ज्ञायते खलु। अयं प्रधानयागः, अयं फलं न यच्छति, अतः अङ्गभूतः ज्ञायते। तयोः अङ्गाङ्गीभावः एतादृश सन्निधिपाठात् क्रियते। तर्हि सन्निधिपाठस्य लक्षणं किं? सुलभेन वक्तव्यं चेत् सामीप्यम् इत्यर्थः। लक्षणम् उच्यते वैकृताङ्गं। वैकृताङ्गं नाम विकृतौ पठितं यदस्ति तदङ्गं, प्राकृताङ्ग अननुवादेन विहितं। प्राकृताङ्ग अननुवादेन विहितं नाम प्रकृतितः यत् अङ्गमागतं यूपादिकं तदङ्गम् अनूद्य यद्विहितं औदुम्बरत्वादिकं तादृशं किं न स्वीकर्तव्यं खलु, तद्भिन्नम् इत्यर्थः। प्राकृताङ्ग अननुवादेन विहितम्, अनुवादेन विधानं न कर्तव्यं। प्राकृताङ्गम् अनूद्य न विधेयं। वैकृताङ्गं स्यात् एकं जातं, विकृतौ पठितं नूतनम् अङ्गं स्यात् एकं। प्राकृताङ्ग अननुवादेन विहितं, प्राकृताङ्ग अनुवादेन विहितं न स्यात् इति द्वितीयं। तृतीयं किं? सन्दंश अपतितं। किमर्थम्? एतत् सर्वं भवति चेत् किं भवति? मध्ये विशेषणद्वयं दत्तं, सन्दंश अपतितं। सन्दंशे न स्यात्, सन्दंशे प्रविष्टः पदार्थः न स्यात् इत्युक्तं। किमर्थं? सन्दंशः भवति चेत् प्रकरणं भवति, प्रकरणस्य उदाहरणं भवति। अस्माभिः कस्य उदाहरणं देयं? स्थानस्य उदाहरणं देयं, प्रकरणस्य उदाहरणं न दीयते इदानीं खलु। अतः सा न्यायशास्त्रे तद्भिन्नत्वं निवेश्यते खलु, एतद्भिन्नं तद्भिन्नं। तद्वदेव अत्र सन्दंश अपतितम् इति, सन्दंशपतितत्वं स्यात्। अनन्तरं प्रकृताङ्ग अनुवादेन विहितं न स्यात् इति द्वयं, विशेषणद्वयम्। अनन्तरं विकृतियागं प्रति तदङ्गं भवति, यस्य विधानं सन्दंशे न विहितं, यदङ्गं सन्दंशे पतितं नास्ति, प्राकृताङ्ग अनुवादेन यद् विहितं नास्ति, वैकृतम् अङ्गं यद् भवति तस्य विकृतिं प्रति अङ्गत्वम् इति। एतदेव उक्तं सन्निधिपाठे। यथा यानि तु वैकृतानि अङ्गानि प्राकृताङ्ग अननुवादेन विहितानि सन्दंश अपतितानि तेषां विकृत्यर्थत्वं सन्निधिपाठ। सन्निधिपाठ समीपे पठनम्। अवगतं वा? एतत् उपहोमः इति अङ्गं, तस्य अङ्गत्वं निश्चितं, कं प्रति अङ्गत्वम् इति अस्माभिः चिन्तनीयं। यतोहि तत् फलं न जनयति। स्वर्गकामः इत्यादि रूपेण
फलसमर्पणं तेन वाक्येन न क्रियते, विधायकवाक्येन, विधिना। अतः तस्य अङ्गत्वं निश्चितम्, अङ्गत्वं ज्ञायते। कं प्रति अङ्गत्वं न ज्ञायते, अङ्गम् इति ज्ञायते खलु। हा, अन्यः न्यायः अस्ति, किं फलवत्सन्निधौ अफलं तदङ्गम् खलु। फलवत्सन्निधौ अयं यागः फलवान् अस्ति, किमर्थम्? अधिकारवाक्येन फलस्य निर्देशः क्रियते। फलं यच्छति इत्युक्ते प्रधानयागः। तत्सन्निधौ यदस्ति अफलं फलरहितं तत् किम् अङ्गं भवति। यागस्य प्रकरणं भिन्नं। कुत्र? तत्र अतः कल्पना क्रियते, स्वर्गस्य कल्पना क्रियते। अत्र फलं विहितं, सः प्रश्नः अत्र उत्थाप्यते अग्रे। किमर्थं? यस्मात् कारणात् द्वाभ्याम् एकत्र स्थितम्, अतः तयोर्मध्ये सम्बन्धः कल्पनीयः। विश्वजिद्यागेन फले कल्प्यमाने किं भवति? एकत्र अवस्थानं व्यर्थं। किमर्थम्? अत्रैव पठनम्, अन्यत्र पठितुं शक्यते स्म, अन्यत्र पठनं भवितुं शक्यते स्म। किमर्थम् एकत्र पठितं? प्रधानस्य पार्श्वे किमर्थं पठितं? यस्मात् कारणात् प्रधानस्य पार्श्वे पठितं, तस्मात् कारणात् अर्थतः एव ज्ञायते तद् एतत् प्रति फलवत्सन्निधौ विद्यमानस्य प्रधानस्य अङ्गत्वम् खलु। अग्रे अत्रैव प्रश्नः क्रियते, भवत्या पठित्वा आगतं वा? अग्रे किं पठनीयं? कदाचित् केचन निर्दिशन्ति, अग्रिमकक्षायां यत् पाठ्यते तदपि एकवारं पठित्वा गन्तव्यं, टीकादिकं पठित्वा गन्तव्यं, तदा ज्ञायते इति। अत्रैव अस्ति, पश्यामः। यानि तु वैकृतानि अङ्गानि प्राकृताङ्ग अननुवादेन विहितानि सन्दंश अपतितानि तेषां विकृत्यर्थत्वं सन्निधिपाठात्। तेषां हि, तेषां नाम तेषां केषां? अग्रे किञ्चित् पश्यामश्चेत् ज्ञायते। कैमर्थ्याकाङ्क्षायां, कैमर्थ्याकाङ्क्षा कस्य भवति? अङ्गानां खलु, अपूर्वाणाम् अङ्गानां, नूतनानाम् अङ्गानां, वैकृताङ्गानां। कैमर्थ्याकाङ्क्षायां, कैमर्थ्याकाङ्क्षा नाम साध्याकाङ्क्षा। साध्याकाङ्क्षायां, साध्याकाङ्क्षा कस्य भवति? अङ्गस्य एव भवति, प्रधानस्य न भवति। प्रधानस्य किं साध्यं निर्दिष्टं। कैमर्थ्याकाङ्क्षायां फलवत् विकृत्य पूर्वमेव भाव्यत्वेन सम्बध्यते। तर्हि किं साध्यं चेत् विकृतिरस्ति फलवती खलु, फलं यच्छति विकृति। फलं कदा यच्छति? अपूर्वद्वारा, अपूर्वमुखेन। तर्हि अपूर्वं किं? पूर्वम् उपस्थितं। प्रधानस्य अपूर्वं वा अथवा अङ्गापूर्वं वा इत्यादिकं बहु चिन्तितं ह्यः। यस्य आदौ उपस्थितिः तस्यैव ग्रहणं खलु। समीप आपणे यदि लवणं लभ्यते, दूरस्थ आपणं गत्वा तद् लवणं किं न स्वीक्रियते खलु, विक्रीणीते खलु। अतः किं कर्तव्यं? विकृत्यपूर्वमेव भाव्यत्वेन सम्बध्यते। विकृतेः अपूर्वमेव भाव्यमिति एतदेव साध्यं खलु। भवत्या प्रश्नः कृतः, किमर्थम् एतदेव स्वीकर्तव्यं, फलम् अन्यत् इति वक्तुं शक्यते? एतत् समीपे अस्ति, विकृत्यपूर्वं समीपस्थं, विप्रकृष्टस्य कल्पना न कर्तव्या। अनन्तरम् अत्र किम् एकत्र पठितम् इत्यतः लाघवमस्ति, पार्श्वे अस्ति, पार्श्वे अपूर्वस्य अवस्थितिरस्ति। अग्रे उच्यते किम्? अतः एव तेषु न विश्वजिन्यायावतारः। तेषु नाम वैकृताङ्गेषु अङ्गेषु विश्वजित् न्यायस्य अवतारः नास्ति, न्यायस्य अवतरणं नास्ति खलु। किमर्थं? विश्वजिन्यायः कः? पूर्वमागतं वा? आगतं। स्वर्गः इति फलं, स्वर्गः फलं, तेन किम्? विश्वजिन्यायो जातो वा? स्वर्गः फलं, वृष्टिः फलं, धनं फलं, विश्वजिन्यायः समाप्तः। पूर्वमागतं खलु, सुलभमस्ति। विश्वजिता यजेत इति वाक्यं, विश्वजिता यजेत।
इदानीं मया किमपि उच्यते, किमपि एकं पुस्तकं पठित्वा आगच्छतु, तत्र किमपि पुस्तकं प्रधानं पुस्तकं नास्ति, किमपि नास्ति तत्र, प्रधान अंशाः ज्ञातव्याः अंशाः केऽपि न सन्ति, मया पठित्वा आगम्यताम् इति उच्यते। तदा भवत्या पठ्यते वा, अथवा एतत् कार्यं कृत्वा आगम्यताम्, किं कियत् दूरं तिरुमलां प्रति गम्यताम् इति न उच्यते। किमर्थं, कदाचित् पुण्यं भवति। मया किम् उच्यते, बस् स्टाण्ड् प्रति गत्वा आगम्यताम् इति उच्यते, किमपि पुण्यं नास्ति खलु। तर्हि मया उक्तं चेत् भवत्या गम्यते वा, भवान् गच्छति वा, किमर्थं न गच्छति, फलं किमपि न लभ्यते। तो आदौ आकाङ्क्षा, यत्किमपि कार्यं दद्मः, यत्किमपि कार्यं कुर्मः, तत्र आदौ आकाङ्क्षा मम साध्यं किं, मम फलं किम्। तर्हि एतत् कार्यं करोतु इति उच्यमाने मम साध्यं किम् इति अन्तः विचारः भवति मनसि, साक्षात् झटिति एतद्विना कार्यं न कुर्मः। तो हि लौकिकः न्यायः अस्ति खलु, अस्ति फलमनुद्दिश्य न मन्दोऽपि प्रवर्तते, फलं विना मन्दोऽपि कार्यं न करोति। तर्हि फलं किम् इति अवश्यम् आकाङ्क्षा, फलं लभ्यते आदौ साध्याकाङ्क्षा खलु। परन्तु अत्र साध्यं न निर्दिष्टं, विश्वजिता यजेत, विश्वजित्यागं करोतु खलु। किं लभ्यते नोक्तं, फलं न लभ्यते चेत् वयं कार्यं न कुर्मः खलु। तर्हि किम्, अवश्यं फलं कल्पनीयं। यदि कोऽपि न प्रवर्तते, विधेः वैयर्थ्यं भवति, वेदवाक्यस्य वैयर्थ्यं भवति, कोऽपि न प्रवर्तते। इदानीं मया किम् उच्यते, भवन्तः पीपीटी आगच्छन्तु, आनयन्तु, मया उक्तं, केनापि कृतं चेत् मम वाक्यस्य सार्थक्यं जातम्, एकेन क्रियते चेदपि अलं, मया उक्तम् एकं कार्यं सम्पादितं खलु, मम वाक्यं सार्थकं जातं। नो चेत् किं, केनापि न क्रियते चेत् मद्वाक्यं व्यर्थं भवति, फलं नास्ति, निष्फलं जातं खलु। तर्हि किं कर्तव्यं, किमपि फलं वक्तव्यं, नो चेत् प्रवृत्तिर्नास्ति, विधेः वैयर्थ्यं भवति। तर्हि फलं किम् इति वक्तव्यम् अवश्यं। फलं किम् इत्युक्ते अत्र अपेक्षितः विषयः कः, पार्श्वे एकं फलं कल्पनीयं, तत् फलम् अत्रापि कल्पनीयं, फलं नास्ति, यत्र फलं नास्ति तत् फलं कल्पनीयम्, अपेक्षितः विषयः। अग्रे विश्वजिताधिकरणे किं क्रियते, एकं फलं कल्पनीयं वा अनेकानि फलानि कल्पनीयानि वा इति। अनेकानि फलानि इति पूर्वपक्षं कृत्वा एकमेव फलं कल्पनीयं, तर्हि लाघवात् बहु कल्पनीयं, अपूर्वम् इत्यादिकं बहु कल्पनीयम्। एकं फलम् इत्युक्तम्, एकं फलं चेत् किम् इत्युक्ते स्वर्गः फलं। किमर्थं, सः स्वर्गः स्यात् सर्वान् प्रति अविशिष्टत्वात्, एतद् दत्तं वा सूत्रं पूर्वं, सः कल्प्यमानः फलविशेषः स्वर्गः एव स्यात्। किमर्थं, सर्वान् प्रति अविशिष्टत्वात्, सर्वैः अपेक्षितं, कस्यापि पार्श्वे स्वर्गः नास्ति। कदाचित् एकस्य पार्श्वे धनं स्यात्, एकस्य पार्श्वे जलम् इत्यादिकं स्यात्, पशुः इत्यादिकं स्यात्, परन्तु यस्य कस्यापि पार्श्वे स्वर्गः नास्ति, अतः अवश्यं स्वर्गः फलम् इति सर्वाभिलषितत्वात् तदेव फलम् इति। तर्हि यत्र फलं न श्रूयते स्वर्गः फलम् इति कल्प्यते। अवगतं वा, विश्वजिन्यायेन एतदेव कार्यं, यत्र फलं न श्रूयते तत्र फलकल्पना। अत्र अपेक्षितविषयः, स्वर्गस्यापि अपेक्षा नास्ति, तत्र फलं न श्रूयते, किमर्थं, विधिना प्रवृत्तिः सम्पादनीया। शाब्दीभावनायाः साध्यं किम्, अर्थीभावना। अर्थीभावना नाम किम्, अर्थीभावना नाम का, प्रवृत्तिः, प्रयत्नः। तर्हि प्रेरणा, प्रवर्तना नाम प्रेरणा, प्रेरणायाः फलं किं, प्रवृत्तिः खलु। तर्हि अत्र विधिरस्ति, विधिर्नाम प्रेरणा अस्ति, अग्रे किं स्यात्, प्रवृत्तिः स्यात्। प्रवृत्तिः कदा भवति, फलं विना न भवति, न मन्दोऽपि प्रवर्तते खलु, प्रवृत्तिः फलं विना न भवति। तर्हि किम्, अवश्यं फलम् अस्ति इति। किं फलं, स्वर्गादिकं फलं खलु। अत्रापि तर्हि फलं कल्पनीयं, न्यायेन स्वर्गः फलम् इति कल्पनीयं। फलं यत्किमपि फलम्, एकं फलम् अस्ति चेत् प्रवृत्तिर्भवति खलु, परन्तु सर्वाभिलषितत्वात् स्वर्गः फलम् इत्युक्तं, तदेव उक्तम्। अतः एव तेषु न विश्वजिन्यायावतारः, विश्वजिन्यायस्य अवतरणं नास्ति, प्रसक्तिर्नास्ति। स्वतन्त्रफलार्थत्वे विकृतिसन्निधिपाठ अनर्थक्यापत्तेश्च। इदानीं भवत्या यः प्रश्नः कृतः तस्य समाधानं, स्वतन्त्रफलार्थत्वे,
स्वतन्त्रफलकत्वे यदि स्वतन्त्रं फलं स्यात् उपहोमस्य पृथक् फलं स्यात् प्रधानं प्रति उपकारः एव फलम् इदानीं प्रधानं प्रति किं करोति उपकारं जनयति तदेव फलं यदि पार्थक्येन फलम् अस्ति इति चिन्त्यते तदा किं विकृतिसन्निधिपाठ अनर्थक्यापत्तेः विकृतिसन्निधिर्नाम पार्श्वे पठनं विकृतिप्रधानस्य पार्श्वे पठनं व्यर्थं भवति खलु पत्तेश्च परन्तु इदानीं तु नास्ति किमर्थम् अस्माभिः विश्वज्ञानेन स्वर्गः न कल्पितः उपहोमस्य फलं स्वर्गः इति न कल्पितं किं कल्पितं प्रधानं प्रति उपकरोति इत्येव स्वीकृतं तर्हि प्रधानपार्श्वे पठनं व्यर्थं न भवति तर्हि इदानीं किं सन्निधिपाठात् पार्श्वे पठितम् इत्यतः एकत्र पठितं स्थानम् इत्युक्तं एकत्र सामीप्ये पठनम् एकत्र पठनम् एवं पार्श्वे पठितम् इत्यतः उपहोमः अङ्गं भवति विकृतिप्रधानं प्रति अनन्तरं तृतीयं स्थानस्य निरूपणं कर्तव्यं नाम विभागत्रयमस्ति स्वयं निरूपितम् अतिरिक्तं निरूपणीयम् अतिरिक्तं किं स्थानस्य अतिरिक्तप्रकारः कः अनुष्ठानसादृश्यं त्यक्तमासीत् तस्य विवरणं क्रियते पाठसादृश्यस्य इदानीम् अनुष्ठानसादृश्यं किं पशुधर्माणाम् अग्निशोमीयार्थत्वम् अनुष्ठानसादृश्यात् यस्मिन् दिने अनुष्ठानसादृश्यं नाम किं समानकाले समानदेशे अनुष्ठानं यस्मिन् दिने अग्निशोमीयः अनुष्ठीयते तस्मिन् दिने पशुधर्माणाम् अनुष्ठानं क्रियते धर्मः नाम अङ्गं पशुअङ्गानि अनुष्ठितानि भवन्ति कस्मिन् दिने यस्मिन् दिने अग्निशोमीयस्य अग्रे गम्यताम् ज्योतिष्ठोमः इति कश्चन यागविशेषः खलु सोमयागः ज्योतिष्ठोमे किमस्ति त्रयः पशुयागाः सन्ति किं चतुर्थदिने अग्निशोमीयः अनन्तरं सवनीयः तदन्ते अववृतः इति यागत्रयं पठितम् अग्निशोमीय सवनीय अनुबन्ध्य इति यागत्रयं पठितं खलु अनन्तरं पठ्यतां लिख्यताम् अनन्तरं पूर्वं द्रष्टव्यं किमुक्तम् अग्निशोमीयः चतुर्थदिने एतत् संख्या किं करोति दिनं दर्शयति चतुर्थदिने अग्निशोमीययागः पञ्चमदिने सवनीययागः अन्तिमदिने अनुबन्ध्ययागः अग्निशोमीयः कस्मिन् दिने अनुष्ठीयते चतुर्थदिने अग्निशोमीय पशुयागः अनुष्ठीयते तस्मिन्नेव दिने पशुअङ्गानि पठितानि पशुं प्रति पशुयागं प्रति अङ्गं पशुं प्रति अङ्गं किं किम् उपाकरणं नियोजनं पर्यग्निकरणं नियोजनं बन्धनम् इत्यादिकं कं प्रति क्रियते आज्यं प्रति क्रियते वा आज्यस्य बन्धनं यूपे क्रियते वा तर्हि कं प्रति अङ्गं पशुं प्रति अङ्गं पशुम् अङ्गम् इति साक्षात् ज्ञायते पशुं प्रति अङ्गं परन्तु कं पशुं प्रति अङ्गं न ज्ञायते खलु अङ्गत्वं ज्ञायते किमर्थं पशुधर्माः इति यतः योग्यतानुसारेण पशुं प्रत्येव अङ्गम् इति ज्ञायते आज्यं प्रति अङ्गं नास्ति क्षीरं प्रति इत्यादिकं अङ्गं नास्ति अथवा अन्यद्रव्यं प्रति पशु अतिरिक्तद्रव्यं प्रति अङ्गं नास्ति प्रधानयागः अस्ति तस्मिन्नेव दिने अनुष्ठीयते अग्निशोमीय पशुयागः समानदेशाः आगताः एकस्मिन् दिने एकस्मिन् देशे एकस्मिन् काले खलु अङ्गद्वयोः अवस्थितिः अस्ति चतुर्थदिने अग्निशोमीय पशोः अनुष्ठानं तस्मिन्नेव दिने पशुअङ्गानामपि अनुष्ठानम् अयमपि पशुयागः तदपि पशुसम्बद्धम् अङ्गम् अतः अग्निशोमीयं प्रति अङ्गं भवति एकस्मिन् दिने तेषाम् अनुष्ठानम् अस्ति इत्यर्थः अवगतं वा सवनीयं प्रति अङ्गं नास्ति यद्यपि पशुयागः सवनीयं प्रति अङ्गं नास्ति किमर्थं पञ्चमदिने सवनीयस्य अनुष्ठानं चतुर्थदिने एतेषाम् अङ्गानाम् अनुष्ठानम् इदानीं किं समानदेशः नास्ति देशसामान्यं नास्ति समानदेशता नास्ति एककाल अनुष्ठानत्वं नास्ति एकस्मिन् काले अनुष्ठानं न क्रियते खलु अतः इदानीं पठामः ज्ञायते पशुधर्माः के सन्ति उपाकरणं नियोजनं पर्यग्निकरणम् इत्यादिकं पशुधर्माणाम् अग्निशोमीयार्थत्वम्
अग्निशोम्यार्थत्वं नाम षष्ठीत्वम् अस्ति, तत् निष्कासनीयं। प्रथमविभक्तौ परिवर्तनीयं। पशुधर्मः अग्निशोम्यार्थः नाम अग्निशोम्यं प्रति पशुपङ्गं भवति। अग्निशोम्यं प्रति किमर्थम्? अनुष्ठानसादेश्यात्। अनुष्ठानकालः अनुष्ठानदेशः समानः अस्ति। औपवसत्ते अग्नि अग्निशोमीयः पशुः अनुष्ठीयते। उपवसत् इति इष्टिः तस्मिन् दिने क्रियते, चतुर्थदिने क्रियते। अतः तद्दिनं भवति औपवसत्यम् अहः खलु। तस्मिन् चतुर्थदिने किं क्रियते? तस्मिन्नेव दिने औपवसत्ते अग्नि दिने अग्निशोमीयः अनुष्ठीयते। तदेव उक्तम्, औपवसत्ते अग्नि अग्निशोमीयः पशुः अनुष्ठीयते। तस्मिन्नेव दिने ते धर्माः पठ्यन्ते। ते धर्माः नाम पश्वङ्गानि पठितानि। कस्मिन् दिने? तस्मिन्नेव दिने नाम कस्मिन् दिने? औपवसत्ते अग्नि चतुर्थे दिने। अतः तेषां कैमर्थ्याकाङ्क्षायाम् अनुष्ठेयत्वेन उपस्थितं पश्वपूर्वमेव भाव्यत्वेन सम्बध्यते। तेषां कैमर्थ्याकाङ्क्षायां, तेषां नाम केषां? पश्वङ्गानां कैमर्थ्याकाङ्क्षा यदा भवति, कदाचित् अन्यत् उत्तरं स्यात् इति मया झटिति वक्तव्यम्। यदा समीचीनम् उत्तरं भवति तदेव झटिति ग्राह्यं। नो चेत् कदाचित् अन्येन अन्यया असमीचीनम् उत्तरं भवति सभायां सम्यक्। अग्निशोमीयस्य तस्मिन्नेव दिने ते धर्माः पठ्यन्ते। अतः तेषां कैमर्थ्याकाङ्क्षायाम् अनुष्ठेयत्वेन उपस्थितं पश्वपूर्वम्। तस्मिन् दिने पशुयागः अनुष्ठीयते, अग्निशोम्यपशुयागः। तद् अपूर्वम् उपस्थितं भवति चतुर्थदिने खलु। अग्निशोमीयपशुयागस्य अपूर्वम् उपस्थितं भवति चतुर्थदिने। पञ्चमदिने अपूर्वम् उपस्थितं भवति सवनीयस्य, तद् दूरे जातम्। अन्यः पशुयागः नास्ति, अथवा अनुबन्ध्यः अस्ति, ततोपि दूरे अस्ति तदपूर्वं। तर्हि किम् अपूर्वं समीपे अस्ति? अग्निशोम्य अपूर्वमेव पूर्वमस्ति, तदेव स्वीकुर्मः समीपस्थत्वा भाव्यत्वेन सम्बध्यते। अतः युक्तम् अनुष्ठानसादेश्यात् तदर्थत्वं तेषां। तदर्थत्वं नाम अग्निशोमीय अर्थत्वं तेषां नाम पश्वङ्गानाम् अग्निशोमीय अर्थत्वं। प्रमाणं किम्? अनुष्ठानसादेश्यम्। अनुष्ठानसादेश्यं नाम किम्? स्थानं नाम किम्? स्थानम् इति जनरल् जातं खलु। स्थानम् इत्युक्ते जनरल् आन्सर्। शास्त्री छात्राः जनरल्। कः व्यक्तिविशेषः इति वक्तव्यं। कः? किं प्रमाणम्? अनुष्ठानसादेश्यम्। अनुष्ठानसादेश्यं नाम एकस्मिन् समानकाले अनुष्ठानं, समानदेशे अनुष्ठानं खलु। अनन्तरं न च पाठसादेश्यात् ते पाठसादेश्यादेव तत् किं न स्यात् इति वाच्यम्। पाठसादेश्यात् किमर्थं न खलु। पूर्वं दत्तं पाठसादेश्यं किं, तत् स्वीकर्तव्यम्। अत्र अनुष्ठानसादेश्यस्य उदाहरणं दत्तं, पाठसादेश्यस्य उदाहरणं भवितुम् अर्हति खलु। अनुष्ठानसादेश्यस्य उदाहरणं कुतः भवति इति प्रश्नः। अग्निशोमीयस्य पशोः क्रयसन्निधौ पाठः। अग्निशोम्यस्य विधानं कुत्र अस्ति? क्रयसन्निधौ। अत्र किं फाण्ट् सः न करोति, अतः किं विकारः अग्रे आगतः। सोमक्रयः। सोमक्रयः कुत्र? द्वितीयदिने खलु। सोमक्रयस्य पार्श्वे यस्मिन् दिने सोमस्य क्रयणं कर्तव्यं, किं दत्वा क्रयणं क्रियते? सोमक्रयः केन द्रव्येण क्रियते? किमपि आगतं वा? 20,000 देयं, 10,000 देयम् इति किमपि अस्ति वा? करुणया पिङ्गाक्षा इति पूर्वम् आगतं। तर्हि सोमक्रयः यस्मिन् दिने क्रियते तस्मिन्नेव दिने किं कर्तव्यम्? अस्मिन् अस्य पाठः अस्ति, अग्निशोम्यस्य पाठः अस्ति। अग्निशोमीयस्य पशोः
क्रियासन्निधौ पाठः, क्रियासन्निधौ पठनमस्ति। क्रियासन्निधिः नाम द्वितीयदिने पठनमस्ति, अतः पाठसादृश्यं नास्ति। एकत्र पाठः भवति चेत् पाठसादृश्यम्, एकत्र पाठो नास्ति। इदानीम् अग्निशोम्यस्य पाठः द्वितीयदिने अस्ति, चतुर्थदिने अङ्गानां पाठः अस्ति। न च क्रयसन्निधौ तस्य पाठे तदनुष्ठानमपि तत्र स्यात् इति वाच्यम्। अस्य अर्थकः, अस्याः पङ्क्तेः अर्थकः। न च क्रयसन्निधौ तस्य पाठे तदनुष्ठानम् अपि तत्र स्यात् इति न च वाच्यम्। नाम कः अर्थः? क्रयसन्निधौ द्वितीयदिने तस्य पाठे, तस्य नाम अग्निशोम्यस्य पाठे, अग्निशोम्यस्य विधाने तदनुष्ठानम्, अग्निशोम्यस्य अनुष्ठानम् अपि तत्र स्यात्। तत्र स्यात् नाम कुत्र? द्वितीयदिने एव स्यात्। यत्र विधानं तत्र कर्तव्यं खलु। परीक्षाम् अत्र लिखतु इति परीक्षा वयं छात्रं प्रति वदामः, अस्मिन् स्थाने उपविश्य लिखतु इति। सः किं करोति? अध्यापकः यदि न पश्यति, मोबैल् पश्यति, सः किं करोति? छात्रः पार्श्वे, अन्यत्र पार्श्वे गत्वा उपविशति खलु, लिखितुं शक्यते। तर्हि किं, यत्र विधानं तत्रैव किं कर्तव्यम्? अनुष्ठानं कर्तव्यं। द्वितीयदिने विहितं, द्वितीयदिने कर्तव्यं, परन्तु अस्माभिः कुत्र अनुष्ठितं? चतुर्थदिने अनुष्ठितं। प्रश्नः भवति वा न वा? यत्र विधानं तत्र अनुष्ठेयं खलु इति समाधानं दीयते। किमिति? स एष द्विदैवत्यः पशुः औपवसत्ते अह्नि आलब्धव्यः इति वचनात् तदनुपपत्तेः, तद् अनुपपद्यते, तन्न सम्भवति। किं न सम्भवति? पूर्वं यः प्रश्नः कृतः तन्न सम्भवति। द्वितीयदिने अनुष्ठानं न सम्भवति, क्रयसन्निधौ अनुष्ठानं न सम्भवति। किमर्थम्? अन्यः विधिः अस्ति। इदानीं पाठसादृश्यस्य उदाहरणं पूर्वं नागतम्, अग्रे आगमिष्यति। ऐन्द्रवायवं गृह्णाति, मैत्रावरणं गृह्णाति, आश्विनं गृह्णाति इति क्रमेण पठितं खलु, परन्तु आश्विनो दशमो गृह्यते इति विधानमस्ति। अग्रे आगमिष्यति क्रमनिरूपणस्य अवसरे। क्रमेण पाठः अस्ति। किम्? ऐन्द्रवायवं गृह्णाति, मैत्रावरणं गृह्णाति, आश्विनं गृह्णाति। तृतीयस्थाने आश्विनग्रहस्य ग्रहणं कर्तव्यं खलु, परन्तु अनुष्ठानं कदा क्रियते इत्युक्ते दशमस्थाने। किमर्थं दशमस्थाने क्रियते इत्युक्ते आश्विनो दशमो गृह्यते इति अन्यः विधिः। आश्विनो दशमो गृह्यते, दशमस्थाने आश्विनग्रहस्य ग्रहणं कर्तव्यं। पाठः वदति दशमदिने इति, अवगतं वा? परन्तु विधिः वदति किमिति? दशमस्थाने ग्राह्यमिति। अग्रे प्रमाणयोः प्राबल्यदौर्बल्यविचारः भवति। क्रमबोधकप्रमाणानि सन्ति षट्। श्रुत्यर्थपाठस्थान मुख्यप्रवृत्तयः इति षट् प्रमाणानि सन्ति। नेट् इत्यादिकं परीक्षा लेखनीया वा? नेट् परीक्षा, तर्हि एतत् सर्वं कण्ठस्थीकर्तव्यं खलु। यदि JRF प्राप्तव्यं तर्हि अवश्यम् एतत् सर्वं रटनीयं, सत्यं वा न वा? किमिति? क्रमबोधकप्रमाणानि सन्ति षट्, श्रुतिः इति एकं, नाम साक्षात् क्रमबोधकः शब्दः अस्ति चेत् श्रुतिः। दशमस्थाने, प्रथमस्थाने, तृतीयस्थाने, अस्मिन् स्थाने, तस्मिन् स्थाने इति विधानमस्ति चेत् तत् श्रुतिः भवति। पाठः इत्युक्ते वेदवाक्यानां क्रमः। अत्र पङ्क्तिः दृश्यते, किं? 43 पेज् नम्बर् मध्ये किमस्ति? इत्यादीनाम् इत्यारब्धं खलु, इत्यादीनां। तर्हि प्रथमा पङ्क्ति एवं, द्वितीया पङ्क्तिः इत्येवम् इति, अनन्तरं प्रथमतः इत्यस्ति। अयं कः क्रमः? पाठक्रमः खलु। वेदवाक्यानां पाठः यथा अस्ति तद् पाठक्रमः इति उच्यते। पाठक्रमापेक्षया श्रुतिक्रमः प्रबलः खलु। तर्हि श्रुतिः किं वदति तथा अनुष्ठेयम्। इदानीं किमस्ति? द्वितीयस्थाने विधानमस्ति, पाठः द्वितीयस्थाने अस्ति, द्वितीयदिने अस्ति, परन्तु द्वितीयदिने अनुष्ठानं न क्रियते। किमर्थं? पाठक्रमापेक्षया श्रुतिक्रमः प्रबलः। श्रुतिः किं वदति? श्रुतिः किं वदति इत्युक्ते दशमस्थाने यथा उक्तं तत्र, अत्रापि स एष, अत्र अस्ति वाक्यं किं? स एष द्विदैवत्यः पशुः
औपवसत्ते अग्नि आलब्धव्यः द्विदैवत्यः अग्निशोम्यः इति नोक्तं साक्षात् देवताद्वयं यस्मिन् यागे अस्ति सः यागः तस्मिन् दिने कर्तव्यः इति द्विदेवताकः यागः कः अग्निशोम्यः अग्नि प्लस सोमः खलु देवताद्वयमस्ति खलु नाम अधिष्ठानभेदः देवतात्वम् एकम् अधिष्ठानं भिन्नम् एतद्वयं कुत्र अस्ति द्विदैवत्यं कुत्र अस्ति अग्निशोमी अस्ति अतः अग्निशोमीयः इति स्वीकृतम् अग्निशोमीयः सः यागः कुत्र कर्तव्यः औपवसत्ते अग्नि औपवसत्ते औपवसद्दिनं नाम चतुर्थदिनम् आलब्धव्यः नाम यागः कर्तव्यः इति वस्तुतः आलम्बो नाम स्पर्शः आलम्बः खलु पशुस्पर्शः आलम्बो नाम परन्तु द्रव्यदेवता संबन्धात् अनुमीयते अथवा अर्थापत्या अर्थ्यते किमिति यागः इति यद्यपि आलभेत इति क्रियापदमस्ति तिङन्तमस्ति तथापि यागः इति अनुमीयते विनो देवदत्तः इतिवत् अग्निशोम्यस्य विधानमस्ति द्वितीयदिने वाक्यमस्ति अग्निशोमी यागः कर्तव्यः अग्निशोमीयं पशुम् आलभेत इति द्वितीयदिने विधानमस्ति तावदेव यत्र विधानं तत्र कर्तव्यं वस्तुतः एतत् पाठः जातः पाठापेक्षया श्रुतिः प्रबला अग्रे आगम्यते श्वः आरभ्य तदेव पाठ्यते क्रमः पाठक्रमः द्वितीयदिने न क्रियते द्वितीयदिने विहितं द्वितीयदिने कर्तव्यं खलु किमर्थं न क्रियते इति प्रश्नः कक्षायां प्रश्नः क्रियते अद्य पठितुम् अयं विषयः दत्तः किमर्थं भवता कण्ठस्थी न कृतः न क्रियते वा न वा अद्य कर्तुं दत्तः विषयः परन्तु भवता न कृतं खलु यस्मिन् दिने कृतं तस्मिन् दिने कर्तव्यं द्वितीयदिने विहितं द्वितीयदिने कर्तव्यं किमर्थं न क्रियते पाठक्रमः दुर्बलः श्रुतिक्रमः प्रबलः श्रुतिः किं वदति चतुर्थदिने अनुष्ठेयम् इति श्रुतिः प्रबला तर्हि चतुर्थदिने अनुष्ठेयम् अग्निशोम्यस्य अनुष्ठानं कदा चतुर्थदिने तदेव वदति किमिति स एष द्विदैवत्यः पशुः औपवसत्ते अग्नि आलब्धव्यः उपवसत् इति इष्टिः यस्मिन् दिने उपवसत् इति इष्टिः भवति तद्दिनम् औपवसत्यम् आलब्धव्यः नाम यागः कर्तव्यः इति यागः अनुमीयते स्पर्शबोधकः शब्दः तथापि यागः अनुमीयते तथा यदाग्नेयो अष्टाकपालो अमावास्यायां पौर्णमास्याञ्च अच्युतो भवति इति क्रियापदं भवति नाम अस्ति इत्यर्थः तथापि किम् अनुमीयते एवं पुरोडाशाः अस्ति एवम् अग्निदेवता अस्ति इति नाङ्गीक्रियते किम् अङ्गीक्रियते पुरोडाशद्रव्येण अग्निं प्रति यागः कर्तव्यः इति यागत्वेन यागविधानमिति एवमेव आलब्धव्यः इति पदमस्ति चेदपि यागः कर्तव्यः इति तर्हि द्विदैवत्यः यागः कर्तव्यः देवताद्वयस्य स्पर्शः कर्तव्यः इति अर्थो नास्ति द्विदैवत्यः आलब्धव्यः आलम्बो नाम स्पर्शः देवताद्वयस्य स्पर्शः कर्तव्यः खलु यदा मन्दिरेषु देवताप्रतिष्ठापनं क्रियते तदा स्पर्शः क्रियते तदा देवताद्वयस्य स्पर्शः नास्ति तस्मिन् दिने यागः अनुष्ठेयः इति अतः किं तदनुपपत्ते द्वितीयदिने अनुष्ठानं न भवति प्रश्नः तथा अनुष्ठानं न अग्रे न च स्थानात् प्रकरणस्य बलीयस्त्वेन पशुधर्माणां ज्योतिष्ठोमार्थत्वमेव किन्न स्यादिति वाच्यं पुनः प्रश्नः न च आरभ्य वाच्यं पर्यन्तं प्रश्नः स्थानात् प्रकरणस्य बलीयस्त्वेन किमस्ति नाम कः अर्थः कार्यशालायाः नाम किम् तत्र द्वितीया पङ्क्तिः का पङ्क्त्यध्ययनं खलु अध्ययनं केन कर्तव्यं तर्हि एवं भवद्भिः कर्तव्यं पङ्क्तिसमन्वयः कर्तव्यः
खलु किमिति न च स्थानात् प्रकरणस्य बलीयस्त्वेन पशुधर्माणां स्थानात् प्रकरणस्य बलीयस्त्वेन एतत् सर्वं बहुधा उक्तं खलु स्थानापेक्षया प्रकरणं बलीयः इति उक्तं बलीयस्त्वेन पशुधर्माणां पशुअङ्गानां ज्योतिष्ठोमार्थत्वमेव किन्न स्यात् ज्योतिष्ठोमं प्रति अङ्गं किमर्थं न किमर्थम् एतत् प्रकरणं किमस्ति चित्रं दृश्यतां प्रकरणं किमस्ति ज्योतिष्ठोमप्रकरणं सोमयागप्रकरणं सोमयागप्रकरणे अङ्गत्वेन अग्निशोम्यपशुयागः पठितः एवं पशुअङ्गानि पठितानि प्रकरणं किमस्ति अग्निशोम्यप्रकरणम् अस्माभिः स्थानप्रमाणेन उच्यमानमस्ति पशु उपाकरणादिकम् अग्निशोम्यं प्रति अङ्गं स्थानेन स्थानं दुर्बलं प्रकरणं प्रबलं किं प्रकरणं ज्योतिष्ठोमप्रकरणं तर्हि प्रकरणप्रमाणेन ज्योतिष्ठोमं प्रति अङ्गम् इति वक्तुं शक्यते परन्तु अस्माभिः अग्निशोम्यं प्रति अङ्गम् इत्युक्तं किमर्थम् एवम् इति प्रश्नः प्रबलप्रमाणं त्यक्त्वा दुर्बलप्रमाणेन विनियोगः किमर्थं भवता क्रियते किं समाधानं स्यात् किम् अपूर्वं पूर्वं लभ्यते इति वा तदपि समीचीनम् अनन्तरं तदेव स एव अर्थः अनन्तरं इदानीं बालकं प्रति शाटिका दीयते सारी सारी धरतु इति वदामश्चेत् योग्यता अस्ति वा योग्यता नास्ति खलु योग्यता नास्ति इति वदामः खलु अन्यत्र किम् उदाहरणं दातुं शक्यते आकाङ्क्षाद्वयं प्रधानस्य आकाङ्क्षा शान्ता न ज्योतिष्ठोम एव प्रधानः आकाङ्क्षाद्वयं वक्तुं शक्यते यतोहि ज्योतिष्ठोमः प्रकृतियागः प्रधानयागः विकृतौ अयं विचारः अतः अङ्गस्यापि आकाङ्क्षा अस्ति प्रधानस्यापि आकाङ्क्षा अस्ति किमर्थं मया एकः दृष्टान्तः प्रदर्शितः ज्योतिष्ठोमप्रकरणे एव अस्ति एतत् सम्बन्धो अस्ति किं स्वीकर्तव्यं योग्यता नास्ति इति उदाहरणं दीयते उत्तरं समाधानं दीयते योग्यता नास्ति किमर्थं पशुं प्रति अङ्गं सोमयागस्य अङ्गम् आसीत् अभिशवः सोमम् अभिशुनोति निष्पीडनम् आज्यस्य क्रियते वा न क्रियते किमर्थं योग्यता नास्ति निष्पीडनस्य अपेक्षा नास्ति योग्यता नास्ति खलु निष्पीडनं कुत्र कर्तव्यं लतादिकम् अस्ति चेत् कर्तव्यं खलु अभिशवस्य आज्यं प्रति योग्यता नास्ति अत्रापि योग्यता नास्ति किमर्थम् उपाकरणं नियोजनं पर्यग्निकरणम् इत्यादिकं किं सोमलतायाः उपाकरणं क्रियते वा सोमलतायाः नियोजनं क्रियते वा नियोजनं स्पष्टं भवति नियोजनं नाम किं यूपे बन्धनं खलु सोमलतायाः बन्धनं कर्तुं शक्यते वा सोमयागं प्रति अङ्गम् इति उक्त्वा पशोः बन्धनं कर्तव्यं तर्हि पशुं प्रत्येव अङ्गं योग्यता तत्रैव अस्ति ज्योतिष्ठोमं प्रति अङ्गम् इति वक्तुं प्रकरणं यद्यपि भवति तथापि योग्यता नास्ति खलु तदेव वदति किं बलीयस्त्वेन पशुधर्माणां ज्योतिष्ठोमार्थत्वम् एव किन्न स्यात् इति वाच्यं किमर्थं न भवति इति न प्रष्टव्यं किमर्थं तस्य सोमयागत्वेन नाम सोमद्रव्यकयागत्वेन सोमद्रव्यकः यागः ज्योतिष्ठोमे द्रव्यं किं सोमः सोमस्य नियोजनम् इत्यादिकं कर्तव्यं वा यूपे बन्धनम् इत्यादिकं नास्ति खलु
सोमयागत्वेन पशुधर्मग्रहणे अयोग्यत्वात्। पशुधर्मग्रहणे योग्यता नास्ति। पशुधर्मं स्वीकृत्य किं कुर्मः? वयं शाटिकां स्वीकृत्य किं कुर्मः खलु? योग्यता नास्ति इत्यतः तदङ्गं बहिष्क्रियते, यद्यपि प्रबलं प्रमाणं खलु। हा। अग्रे कः न्यायः इत्युक्ते अग्रे न्यायः दीयते, आनर्थक्य प्रतिहतानां विपरीतं बलाबलं। विपरीतं विरुद्धं विरुद्धं बलं प्रबलं भवति खलु। विरुद्धं प्रबलं नाम स्थानमेव प्रबलं भवति प्रकरणापेक्षया। प्रकरणं यद्यपि दुर्बलं, स्थानं प्रकरणं प्रबलं, स्थानं दुर्बलं, तथापि विपरीतं किं नाम स्थानं प्रबलं भवति प्रकरणापेक्षया। किमर्थम्? आनर्थक्य प्रतिहतानाम्, आनर्थक्यं सम्भवति इत्यतः, वैयर्थ्यं सम्भवति इत्यतः। वैयर्थ्यधिया प्रतिहतः नष्टः, प्रतिहतिः नाशः खलु। अपेक्षा नास्ति, अनर्थक्यं सोमयागं प्रति अङ्गम् इति स्वीक्रियते वैयर्थ्यं भवति, तेषाम् अङ्गानाम् अनुष्ठानस्य अपेक्षा एव न भवति खलु, तत् सम्बद्धमेव नास्ति। जैमिनी न्यायमालायाम् एतादृश उदाहरणं दत्तं प्रथमाध्याये। स्मृतिः प्रबला, श्रुत्यपेक्षया स्मृतिः प्रबला इति। यद्यपि श्रुतिः प्रबला, स्मृतिः दुर्बला खलु। इतरनिरपेक्षं प्रमाणं भवति श्रुतिः, वेदः। अत्र श्रुतिर्नाम एतादृशप्रमाणं नास्ति, श्रुतिलिङ्गम् इत्यादिकं नास्ति। अत्र श्रुतिः नाम वेदो नास्ति खलु। वेदस्थाने वेदः इतरनिरपेक्षं प्रमाणं भवति, वेदस्य कृते अन्यस्य प्रमाणस्य अपेक्षा नास्ति। स्मृतिं प्रति श्रुतेः अपेक्षा अस्ति खलु। सापेक्षत्वात् स्मृतिः दुर्बला, श्रुतिः प्रबला। तथापि प्रमाणबलाबलापेक्षया प्रमेयबलाबलं बलीयः इति न्यायेन क्वचित् किं भवति, वेदः अपि दुर्बलो भवति स्मृत्यपेक्षया। तद्वदेव अत्रापि, यद्यपि स्थानं किं दुर्बलं परन्तु पदार्थानुसारेण दुर्बलं स्थानं प्रमाणं प्रकरणापेक्षया प्रबलं जातम्। तदेव उच्यते अनर्थक्य प्रतिहतानां विपरीतं बलाबलम् इति न्यायात् स्थानात् पशुयागार्थत्वमेव धर्माणां युक्तं। धर्माणां नाम अङ्गानां युक्तं। पशुयागार्थत्वं, पशुयागः कः? अग्निशोमीययागः। अग्निशोमीययागं प्रत्येव अङ्गं। प्रश्नः कः आसीत्? ज्योतिष्ठोमं प्रति किमर्थम् अङ्गं न भवति? किमर्थं स्थानप्रमाणेन अग्निशोम्यं प्रति अङ्गम् इति वक्तव्यम् इति प्रश्नः। तत्र समाधानं दत्तं, योग्यतानुसारेण अग्निशोम्यं प्रत्येव अङ्गं खलु। न च तेषां तदर्थत्वं प्रकरणादेव किं न स्यात् इति वाच्यं। पुनः प्रश्नः, तेषां नाम पश्वङ्गानां तदर्थत्वं, तत्पदेन किं स्वीकर्तव्यम्? अग्निशोम्यार्थत्वं नास्ति इदानीं। अग्निशोम्यार्थत्वम् इत्यादिकम् उक्तं खलु। पुनः स एव प्रश्नः क्रियते वा? प्रकरणात् किं न स्यात्? अग्निशोम्यार्थत्वं प्रकरणेन किमर्थं न भवति खलु। प्रकरणप्रमाणेन अग्निशोम्यार्थत्वं वदामः, ज्योतिष्ठोम्यार्थत्वं जातं खलु। अग्निशोम्यार्थत्वं किमर्थं नास्ति इति प्रश्नः। तत्र किमुच्यते? अग्निशोमीय कथं भावाकाङ्क्षायाः क्लुप्तोपकारैः प्राकृतधर्मैः एव उपशान्तत्वात् समाधानं दीयते। तर्हि ज्योतिष्ठोमार्थत्वम् इति प्रश्नो नास्ति। तस्य तदर्थत्वं नाम किमर्थम्? वाक्यानुसारेण अपि पङ्क्तिसमन्वयः। कदाचित् किं यत्तत् पदं बहु भवति, येन कुत्र किं स्वीकर्तव्यम् इति ज्ञायते, तदा अग्रिमपङ्क्तिं दृष्ट्वा समन्वयः भवति कदाचित् खलु। अग्निशोमीय कथं भावाकाङ्क्षायाः, अग्निशोमीय विषये अग्रिमपङ्क्तौ उक्तं। तर्हि तदर्थत्वं नाम अग्निशोमीयार्थत्वम्। अग्निशोमीय कथं भावाकाङ्क्षायाः, कथं भावाकाङ्क्षा नाम इति कर्तव्यताकाङ्क्षा। क्लुप्तोपकारैः, क्लुप्तं नाम सिद्धम्, उपकारः सिद्धः। प्रकृतौ विद्यमानानाम् अङ्गानां
कीदृशाः उपकाराः इति सः सिद्धः। इदानीं बैक् द्वयमस्ति, सर्वदा एकं बैक् अस्माभिः चाल्यते, एकं नूतनं बैक् अस्ति, अग्रे झटिति गन्तव्यं, तदा किं क्रियते? नूतन बैक् स्वीक्रियते वा? कदाचित् इच्छा भवति नूतनं बैक् चालयामि इति, खलु। पुरातनं स्वीक्रियते वा? झटिति गन्तव्यं, हास्पिटल् गन्तव्यं, किं स्वीक्रियते? नूतनं स्वीक्रियते वा? पुरातनं स्वीक्रियते वा? हास्पिटल् प्रति गन्तव्यं, पुरातनं स्वीक्रियते। किमर्थम्? उपकारः सिद्धः, कथं चालनीयमिति ज्ञायते, कीदृशम् उपकारम् एतद् यानं यच्छति इति ज्ञायते। नूतनं बैक् चेत् न ज्ञायते, खलु। द्विचक्रिकया कीदृश उपकारः चिन्यते इति न ज्ञायते, खलु। कथं चालयामि, खलु, एतत् सम्यक् चलति वा, अहं चालयितुं शक्नोमि वा, झटिति गन्तव्यम् इत्यादि धिया पुरातन बैक् एव स्वीक्रियते। किमर्थं? पुरातन अङ्गानाम् अनुष्ठानेन उपकारः सिद्धः, क्लिप्तः अस्ति, खलु। प्राकृतानाम् अङ्गानाम् अनुष्ठानेन उपकारः ज्ञातः, अतः तदेव उच्यते क्लुप्तोपकारैः प्राकृतधर्मैः। प्राकृतधर्मैः नाम प्राकृतिकम् अङ्गं, प्रकृतौ पठितम् अङ्गं, धर्मैः एव उपशान्तत्वात्, उपशान्तिः जाता, आकाङ्क्षा शान्ता। कस्य? अग्निशोम्यस्य। अग्निशोम्यस्य आकाङ्क्षा शान्ता अस्ति। अग्निशोम्यः किं? प्रकृतिर्वा विकृतिर्वा? प्रकृतिः। पशुयागं प्रति विकृतिः, यागं प्रति, इतर पशुयागं प्रति अग्निशोम्य पशुयागः प्रकृतिः। तर्हि सः यागः कदापि विकृतिर्न भवति वा? यदि क्षीरं प्रकृतिः, दधि विकृतिः, खलु। नवनीतं प्रति दधि किं? प्रकृतिः। तर्हि दध्नः किं? प्रकारद्वयमस्ति, खलु, आकारद्वयमस्ति, प्रकृतिरपि भवति विकृतिरपि भवति। एवं यागेपि प्रकृतित्वमपि अस्ति विकृतित्वमपि अस्ति, कदाचित् विकृतिर्भवति कदाचित् प्रकृतिर्भवति। अग्निशोम्य कथं भावाकाङ्क्षायाः क्लुप्तोपकारैः प्राकृतधर्मैः इव उपशान्तत्वात्, उपशमनं जातं। तर्हि तान्नाययागप्रकृतिकः किं? सः नाम अग्निशोम्य पशुयागः। किं श्रुतिप्राबल्यस्य चित्रं? श्रुतिः सर्वापेक्षया प्रबला, लिङ्गम् इत्यादिकं दुर्बलं। किमर्थं दुर्बलं? श्रुतिः स्थूला अस्ति, एवं समाख्या किं कृशा इति वा? किमर्थं? साक्षात् विनियोजकं, शीघ्रं प्रवर्तते, शीघ्रप्रवृत्तिरेव कारणं, खलु। आपणं प्रति यदा पृच्छामः तस्य मौल्यं किमिति, कश्चित् वदति चेत् सः आपणिको नास्ति चेदपि स्वीकुर्मः। किमर्थं? शीघ्रं मौल्यं ज्ञातव्यं, तद् मौल्यं अन्येनापि अवगतं, खलु। श्रुतिः किं करोति? साक्षात् अङ्गाङ्गे भावं वदति। श्रुत्यतिरिक्तं किं? विलम्बेन, यतोहि यथा समाख्यया किं क्रियते? स्थानस्य कल्पना क्रियते, स्थानेन प्रकरणकल्पना क्रियते, प्रकरणेन वाक्यकल्पना, अनन्तरं लिङ्गकल्पना, अनन्तरं श्रुतिकल्पना इति श्रुतिकल्पनां कृत्वा विनियोगः क्रियते। अतः श्रुतिः सर्वापेक्षया प्रबला, खलु। अग्रे अग्रे पूर्वं गम्यताम्। अग्निशो किं? सहि सान्नाययागप्रकृतिकः। सान्नाययागः प्रकृतिः यस्य, अग्निशोम्यस्य कृते प्रकृतिः का? सान्नाययागः। सान्नाययागः अग्निशोमीययागस्य प्रकृतिः। उभयोः पशुप्रभवद्रव्यत्वसाम्यात्। पूर्वं प्रकृतिविकृतिभावचिन्तनार्थं किम् अपेक्षते? कल क्या बोला हूँ? प्रकृति विकृति भाव सोचना है तो कैसे समझना? ये प्रकृति है, ये विकृति है। सादृश्यात्, सादृश्यं दृष्ट्वा अंगांगी भावः प्रकृति विकृति भावः चिन्तनीयः, खलु। अत्र किं सादृश्यमस्ति? सान्नाययागः प्रकृतिः इत्युक्तं। कं प्रति? अग्निशोमीयं प्रति। अग्निशोमीययागं प्रति सान्नाययागः प्रकृतिः,
प्रमाणं किम्? उभयोः। उभयोः नाम कयोः? तान्नाय अग्निशोमीययोः पशुप्रभवद्रव्यत्वसाम्यात् सामान्यात्। खलु? किं साम्यमस्ति? समानता का अस्ति? पशुप्रभवद्रव्यत्वं। प्रभवः नाम उत्पत्तिः। पशुना उत्पद्यते। पशुना उत्पद्यते किं? पशुः। पशुना उत्पद्यते पशुः। एवं सान्नायमपि उत्पद्यते। अग्निशोमीययागस्य द्रव्यं किम्? अग्निशोमीयपशुयागः। खलु? पशुः द्रव्यं। पशुः नाम छागः। छागः पशुः द्रव्यम् अग्निशोमीययागे। यद्यपि सोमयागे भवति अङ्गं, सोमयागीयम् अङ्गं, परन्तु सोमयागेपि त्रयः पशुयागाः भवन्ति। सोमयागे अङ्गत्वेन त्रयः पशुयागाः सन्ति। तत्र अग्निशोमीयः अन्यतमः। अग्निशोमीयस्य द्रव्यं किम् इत्युक्ते सोमः नास्ति। सोमयागस्य अङ्गं, परन्तु सोमः द्रव्यं नास्ति। किं द्रव्यं? पशुः द्रव्यं। पशुः कस्मात् लभ्यते? आकाशात् लभ्यते वा? किं कस्मात् लभ्यते? हा, पशुः पशुप्रभवः पशुः। खलु? तर्हि अग्निशोमीय पशु द्रव्यं यदस्ति तत् पशुप्रभवं। खलु? पशुप्रभवद्रव्यं। सान्नायं कस्मात् लभ्यते? सान्नायं नाम सान्नायं दधिपयसि इति न्यायः। सान्नायं दधिपयसि। दधि नाम हा, अनन्तरं पयः। पयः नाम जलं वा? पयः किलालम् अमृतं क्षीरम्। एतद्वयं कस्मात् लभ्यते? पशुतः एव लभ्यते, आकाशात् नास्ति खलु? अथवा हेरिटेज इत्यादिकं नास्ति खलु? अमूल् वा? पशुप्रभवद्रव्यम्। एतद्वयमपि पशुप्रभवद्रव्यं। तदेव उक्तम् उभयोः। उभयोः नाम पूर्वमुक्तं पशुप्रभवद्रव्यत्वं समानता अस्ति। पशुप्रभवद्रव्यत्वांशः समानः द्वयोर्मध्ये। खलु? तर्हि सादृश्यम् आगतम्। तान्नायं वा तत्प्रभवत्वात् इति। तान्नायं वा तत्प्रभवत्वात्। तत्प्रभवत्वात् नाम तत् नाम पशु। तत्शब्देन पशुः स्वीकर्तव्यः। पशुप्रभवत्वात्। तान्नायं वा पशुप्रभवत्वात्। तान्नायं नाम किं? दधिपयसि। दधि भवति एवं पयः भवति। तत्र पशुयागः पयोयागप्रकृतिकः। यागद्वयं स्वीकृतं। दर्शपूर्णमासयोः तत्रापि दर्शे त्रयः यागाः। तत्र ऐन्द्रं दधि ऐन्द्रं पयः इति यागद्वयम्। एतद्वयम् उक्तं। तद्वयं प्रकृतिः इति। द्वयोर्मध्ये कः यागः प्रकृतिः इत्युक्ते पयोयागः प्रकृतिः, क्षीरयागः प्रकृतिः। किमर्थं? साक्षात् पशुप्रभवत्वात्। दधि साक्षात् पशुतः लभ्यते वा? नास्ति। कस्मात् लभ्यते? क्षीरात् लभ्यते। क्षीरम् अतः साक्षात् पशु प्रभवद्रव्यं क्षीरः इत्यतः, क्षीरम् इत्यतः क्षीरस्यैव ग्रहणं, क्षीरयागस्य ग्रहणं। खलु? पशुप्रभवत्वात् साक्षात्। अतः चोदकप्राप्तैः तद्धर्मैः निराकाङ्क्षत्वात्। चोदकप्राप्तैः नाम अतिदेशप्राप्तैः धर्मैः अङ्गैः निराकाङ्क्षत्वात्। आकाङ्क्षा निरस्ता इत्यतः, शान्ता इत्यतः न पशुयागे धर्माणां प्रकरणं विनियोज्य। प्रकरणं नास्ति। खलु? प्रधानस्य आकाङ्क्षा शान्ता अस्ति। अतः किन्तु स्थानं प्रमाणं भवति, नेत्राकाङ्क्षा एव भवति। तदेवं निरूपितः संक्षेपतः स्थानविनियोगः। संक्षेपेण उक्तमिति खलु? बहु संक्षेपेण उक्तमस्ति। इतोपि विस्तृतेन मीमांसाशास्त्रे वयम् उत्पादयन्ति खलु? तच्च समाख्यातः प्रबलं। तच्च नाम प्रकरणं। प्रकरणं वा स्थानं खलु? प्रकृते विद्यमानं स्वीकर्तव्यं। सर्वनाम्ना कस्य परामर्शः क्रियते? यत्तत् इत्यादि सर्वनाम्ना कस्य परामर्शः क्रियते? प्रकृत प्रधान परामर्शकत्वनियमः खलु? प्रकृतं यदस्ति, प्रधानं यदस्ति तस्य परामर्शः क्रियते।
अत्र प्रकृतं किं स्थानविषये चलति, प्रकरणविषये न चलति। यद्यपि प्रकरणं नपुंसकलिङ्गे अस्ति, स्थानं नपुंसकलिङ्गे अस्ति, तत् इति अस्ति नपुंसकलिङ्गे, परन्तु प्रकरणस्य ग्रहणं नास्ति, प्रकृतं स्वीकृतं खलु। स्थानं समाख्यापेक्षया प्रबलम्। स्थानविनियोगे हि पदार्थयोः देशसामान्यलक्षणाः सम्बन्धः प्रत्यक्षः। स्थानं नाम किम् उक्तम्? एकस्मिन् काले एकस्मिन् देशे पठनम् इत्युक्तं नाम पदार्थद्वयम् एकत्र अस्ति। पदार्थद्वयम् एकत्र अस्ति इत्युक्ते किं ज्ञायते? तयोर्मध्ये सम्बन्धः अस्ति इति ज्ञायते खलु। तदेव उक्तं। स्थानविनियोगे हि पदार्थयोः पदार्थद्वयस्य देशसामान्यलक्षणः नाम स्थानं। स्थानं किमस्ति? देशसामान्यरूपः, लक्षणः नाम रूपः, सम्बन्धः प्रत्यक्षो अस्ति। एकस्मिन् काले पठनम् एवम् आकारेण सम्बन्धः प्रत्यक्षः। प्रत्यक्षो नाम सिद्धः खलु, तृप्तः अस्ति, सिद्धो अस्ति, सम्बन्धः ज्ञायते। एकत्र एव पठनात् द्वयोर्मध्ये सम्बन्धः अस्ति खलु। इदानीं बहुभिः एकत्र उपविष्टं खलु, एक एव स्तम्भस्य पुरतः उपविष्टवान्, तस्य दर्शनं मास्तु इति। अन्ये सर्वे एकत्र उपविष्टाः। तर्हि किमर्थम् एकत्र उपविष्टं? एकः सम्बन्धो अस्ति खलु। यद् कार्यशाला छात्रत्वं वा कोऽपि सम्बन्धः अस्ति खलु। एवं प्रत्यक्ष एवं सम्बन्धः सिद्धः खलु। समाख्यातः प्रबलं स्थानविनियोगे हि पदार्थयोः देशसामान्यलक्षणः सम्बन्धः प्रत्यक्षः सिद्धो अस्ति, ज्ञातः अस्ति। समाख्याविनियोगे तु सम्बन्धः न प्रत्यक्षः। समाख्यायाः इदानीं पठनं न जातं। समाख्या नाम पठितं। समाख्याविषये लिङ्गविषये किम् उक्तं? लिङ्गं नाम कीदृशः शब्दः? रूढ्यात्मकः शब्दः। रूढेः स्वीकारे लिङ्गस्य भेदः भवति इत्युक्तं। किं कथं? समाख्या रूढिशब्दः इति स्वीक्रियमाणे समाख्यापेक्षया लिङ्गं भिन्नं भवति, अन्यद् भवति, अन्यदेव प्रमाणं भवति। द्वयोर्मध्ये भेदः भवति, ऐक्यं नास्ति। किमर्थं? लिङ्गं रूढशब्दः, तर्हि समाख्या कीदृशशब्दः? तद् रूढशब्दः, यौगिकशब्दः खलु। समाख्या नाम यौगिकशब्दः। यौगिकशब्दसमाख्यातः लिङ्गस्य रूढ्यात्मकलिङ्गस्य भिन्नत्वात् इति वाक्यमस्ति खलु। लिङ्गं भिन्नं। किमर्थं? रूढपदम्। एतत् कीदृशं पदं? समाख्या नाम यौगिकं पदं। यौगिकपदे किं क्रियते? संबंध न ज्ञायते। स्थान जग में क्या होता है? दो वाक्यों का पठन रहता है, इससे दोनों का संबंध समझ में आता है। इसमें क्या है? समाख्या में पदार्थ दूसरा जग में रहता है, सिर्फ एक के बारे में बोलता है शब्द, ये संबंध दोनों का संबंध पता नहीं चलता। यो संबंध जडिति नावगम्यते। तत्र तो तयो पाठस्थाने स्थानस्थाने भवति संबंधः साक्षात् ज्ञायते खलु। संबंधः क्लिप्तः अस्ति। समाख्या विनियोगे तो संबंधः न प्रत्यक्षः, पदार्थयोः भिन्नदेशत्वात् खलु। समाख्यास्थाने पदार्थयोः भिन्नदेशत्वमस्ति, स्थानस्थाने पदार्थयोः एकत्र पठनमस्ति, समानदेशत्वमस्ति। तत्र भिन्नदेशत्वम्, अत्र समानदेशत्वम्। एवं वैलक्षण्यमपि आगतं तयोर्मध्ये, एवं दौर्बल्यमपि ज्ञातं। तत्र सम्बन्धः प्रत्यक्षो अस्ति, तत्र सम्बन्धः प्रत्यक्षो नास्ति खलु। प्रत्यक्षमस्ति चेत् प्रबलं खलु। दृष्टे सम्भवति अदृष्टफलकल्पनम् अन्यायम् इत्युक्तं। तत्रापि किम् उक्तं? दृष्टं प्रत्यक्षं फलमिदस्ति तदेव कल्पनीयं, दृष्टं न कल्पनीयम् इत्युक्तं। किमर्थं? दृष्टं प्रबलं, प्रत्यक्षं प्रबलं खलु। पूर्वमेव सम्बन्धः सिद्धश्चेत् कल्प्यसम्बन्धापेक्षया सिद्धसम्बन्धः प्रबलः है कि नहीं? एक जग में जाने से 100 रुपये मिलता है बोल के पहले से पता है, दूसरा जग में जाने से क्या मिलता है पता नहीं।
है कि नहीं? 2 शादी में बुलाए बोल के सोचिए, 2 शादी में बुलाए, एक शादी में क्या है, बहुत बढ़िया सजावट है, ये तो उस जाने से कुछ अच्छा खाना मिल सकता है। दूसरा शादी में क्या है, दूसरी शादी में नॉर्मल शादी है कि नहीं? सब कहाँ जाएँगे? जहाँ अच्छा मिलता है पता है, वहीं जाएँगे, है कि नहीं? अथवा यहाँ आदमी अच्छा है, यहाँ जाएँगे, लेकिन दोनों समान है कि नहीं? सब कहाँ जाएँगे? जहाँ अच्छा है, जहाँ संबंध सिद्ध है, क्लिप्त है, प्रत्यक्ष है, वहाँ जाएँगे, क्योंकि वो प्रबल है। जो प्रत्यक्ष है, वो प्रबल है कि नहीं? जो ऑलरेडी ज्ञात है, वो प्रबल है कि नहीं? पूर्वं ज्ञातश्चेत् तत् प्रबलम्, पूर्वं ज्ञातश्चेत् प्रबलं, पूर्वं ज्ञानमस्ति चेत् प्रबलम्। अत्र तु ज्ञानं नास्ति, सम्बन्धः न ज्ञायते। अत्र अनयोर्मध्ये सम्बन्धः प्रत्यक्षतया ज्ञायते, अतः प्रबलम्। न च सा सम्बन्धवाचिका, सम्बन्ध नाम सा नाम समाख्या, स्त्रीलिङ्गे अस्ति सुलभं। सा समाख्या सम्बन्धवाचिका, सम्बन्धबोधिका नास्ति, सम्बन्धं न वदति। स्थानं साक्षात् सम्बन्धं वदति, सम्बन्धं दर्शयन् अस्ति, दर्शयत् अस्ति स्थानं, परन्तु समाख्या न स्थानं दर्शयति, सम्बन्धं न दर्शयति, खलु? न सम्बन्धवाचिका, सम्बन्धं न बोधयति। यौगिकानां शब्दानां द्रव्यवाचकत्वेन, यौगिकः शब्दः किं वदति? द्रव्यं वदति। सर्वत्र यौगिके द्रव्यमेव अभिधीयते। आगतं वा पूर्वं? तुमेने जयत इत्यत्र आगतं वा? यौगिकशब्दः कं वदति? कमर्थं वदति? द्रव्यं वदति। द्रव्यं वदति इत्यतः एकमर्थं वदति इत्युक्ते अन्यः अर्थः तेन न ज्ञायते। तर्हि अन्यमर्थं न वदति, कमर्थं न वदति? सम्बन्धं न वदति, खलु? द्रव्यं वदति यौगिकशब्दः, सम्बन्धं न वदति। यौगिकानां शब्दानां द्रव्यवाचकत्वेन सम्बन्ध अवाचकत्वात् सम्बन्धं न वदति यौगिकशब्दः। तथा हि, तथा हि इति पदप्रयोगः कदा भवति? तथा हि, एवञ्च, तथा हि, एवं वा? यः उक्तं भवता एव उक्तं तद्वत्। इदानीं किं विवरणं क्रियते, तस्य विवरणं, पूर्वं यद् उक्तं तस्य विवरणम्, एवञ्च इति दत्तं, तदा निष्कर्षः वक्तव्यः आसीत्, तदा एवञ्च इति उक्तम्। इदानीं किं निष्कर्षः पूर्वमेव उक्तः, एवं भवति इति, तस्य विवरणं क्रियते तथा हि, खलु? तथा हि समाख्या सम्बन्धसामान्यवाचिका, सम्बन्धवाचिका स्यात् तद् विशेषवाचिका वा? यदि सम्बन्धं वदति समाख्या, तर्हि कीदृशसम्बन्धं वदति इति प्रश्नः। सम्बन्धं न वदति इति सिद्धान्तः, यदि सम्बन्धं वदति तर्हि कीदृशसम्बन्धं वदति? सम्बन्धसामान्यवाचिका, सम्बन्धसामान्यं वदति वा अथवा सम्बन्धविशेषं वदति वा? सामान्यरूपेण सम्बन्धं वदति वा विशेषरूपेण सम्बन्धं वदति वा इति प्रश्नः। अवगतं वा? सम्बन्धं न वदति, यदि वदति इति तर्हि कीदृशं स्यात्, कीदृशं वक्तुम् अर्हति इति प्रश्नं कृत्वा समाधीयते, खलु? सम्बन्धं न वदति इति सिद्धान्तः, सम्बन्धं न वदति इत्यतः तस्य प्राबल्यं। तथा हि समाख्या सम्बन्धसामान्यवाचिका स्यात् तद्विशेषवाचिका वा? नाद्यः, नाम सम्बन्धसामान्यं न वदति। एवं इतोपि विस्ताररूपेण द्रष्टुं, यदि वदति तर्हि कीदृशसम्बन्धः, अग्रे पश्यामः इति। केचन छात्राः किं वदन्ति, इच्छन्ति केवलं सिद्धान्तम् इच्छन्ति, बहु विवरणं मास्तु इति, अतः पूर्वं दत्तम् एवं सिद्धान्तः। केचन छात्राः किं कुर्वन्ति, तया इच्छन्ति, इतोपि विवरणम् अपेक्षितं, मम ज्ञातुम् इच्छा अस्ति, तदर्थम् अयं विचारः। यथा नाद्यः सोमेन यजेत इत्यत्रापि उक्तं खलु, किमुक्तं?
सोमेन यजेत इत्यत्र मतोर्थलक्षणां स्वीकृत्य सोमवता यागेन इष्टं भावयेत् इति वाक्यार्थबोधः इति पूर्वं दत्तं समाप्तं तदेव सिद्धान्तः अनन्तरम् अग्रे किं कृतं प्रायः 20 पुटानि 10 पुटानि जातानि खलु किमर्थम् उक्तम् अन्य प्रकारान्तरेण अन्वयः भवति वा यदि इदानीं किं तदतया चिन्तनं क्रियते यदि सम्बन्धं वदति तर्हि तत्रापि सम्बन्धः उक्तः स्थानप्रमाणेनापि सम्बन्धः उक्तः समाख्ययापि यदि सम्बन्धः उच्यते तर्हि तयोः समप्राबल्यं भवति अनेनापि सम्बन्धः प्रत्यक्षेण उच्यते अनेनापि सम्बन्धः प्रत्यक्षेण तर्हि समप्राबल्यम् आगतम् एकार्थबोधकत्वम् आगतं खलु इदानीं किं सम्बन्धः नोच्यते इत्युक्ते तस्यैव परीक्षणार्थम् एवं विचारः क्रियते कदाचित् वदति वा अथवा एवम् आकारेण वदति वा सोमेन यजेते इति सोमस्य अन्वयः कथं भवति इति कर्तव्यतारूपेण साध्यरूपेण भवति वा अथवा साधनत्वेन भवति वा अथवा सम्बन्धसामान्यरूपेण भवति वा एवं बहुधा चिन्तनं कृतं खलु किमर्थं कृतं पूर्वमेव सिद्धान्तो जातः सोमवता यागेन इष्टं भावयेत् मत्वर्थलक्षणां स्वीकृत्य अन्वयः कर्तव्यः इत्युक्तं खलु तद्वत् तथा हि समाख्या सम्बन्धसामान्यवाचिका स्यात् तद्विशेषवाचिका वा हाँ एते प्रमाणानि अङ्गत्वबोधने सहकुर्वन्ति प्रमाणत्वं किं ज्ञानं किमपि ज्ञानं यच्छति चेत् तत् प्रमाणं जातं प्रमाजनकं प्रमाणं ज्ञानं यच्छति चेत् नूतनं ज्ञानं जनयति चेत् तत् प्रमाणं भवति हाँ विनियोगविधौ सहकारं यच्छन्ति विनियोगविधिं प्रति सहकुर्वन्ति नाम अङ्गाङ्गे विनियोगविधिः किं वदति अङ्गत्वं ज्ञापयति अस्य अङ्गत्वम् इति तत्र सहकारं जनयन्ति उपकारं कुर्वन्ति अङ्गप्रदानसम्बन्धबोधको विधिः सम्बन्धबोधकः एव विनियोगविधिः तस्यैव प्रमाणं तत्र कल्पनाद्वारा कल्पना कथं क्रियते साक्षात् न अङ्गाङ्गीभावः नोच्यते समाख्या किं करोति अनन्तरं सम्बन्धं न वदति अत्र किं कृतं स्थानप्रमाणसमये किं कृतम् अन्यत्राकाङ्क्षा आसीत् अनन्तरं किं कृतं मया विवाहस्य उदाहरणं दत्तं किं तत्र विरोधस्थाने एवं यत्र आकाङ्क्षाद्वयं यत्र एकत्रैव आकाङ्क्षा तत्र किं कर्तव्यम् आकाङ्क्षाद्वय अनुसारेण अनुष्ठानं कर्तव्यम् इति सः अन्यः विचारः यत्र अन्यतराकाङ्क्षया विरोधः एव नास्ति केवलं स्थानम् अस्ति अन्यतराकाङ्क्षा अस्ति तदा किं क्रियते प्रकरणकल्पना क्रियते नाम आकाङ्क्षा उत्थाप्यते खलु आकाङ्क्षाम् उत्थाप्य विनियोगः क्रियते अत्र सम्बन्धः नास्ति चेत् किं कर्तव्यं सम्बन्धज्ञानं ज्ञातव्यं तर्हि कस्य कल्पना कर्तव्या स्थानस्य कल्पना कर्तव्या समाक्षया साक्षात् विनियोगः न क्रियते खलु किं क्रियते स्थानस्य कल्पना क्रियते स्थानं प्रकरणम् एवं जम्पिङ्ग् नास्ति मण्डूकप्रवृत्तिः नास्ति खलु साक्षात् एवं समाख्या वदति अङ्गाङ्गीभावं बोधयति इति न अतः पूर्वम् एवं चित्रं दर्शितं खलु मध्ये मण्डूकप्रवृत्तिः नास्ति किं कर्तव्यं प्रकरणस्य कल्पना कर्तव्या स्थानस्य कल्पना प्रकरणकल्पना अनन्तरमेव श्रुतिकल्पना श्रुतिः वदति अतः श्रुतिः द्विविधा साक्षात् श्रुतिः कल्पिता श्रुतिः खलु तत्र प्रमाणेन किं क्रियते श्रुतेः कल्पना क्रियते साक्षात् श्रुतिस्तु साक्षात् अङ्गाङ्गीभावं बोधयति तर्हि अङ्गाङ्गीभावं कः वदति श्रुतिरेव वदति एते साक्षात् न वदन्ति खलु कल्पनां कृत्वा समाख्यया यौगिकानां शब्दानाम् एतत् जातं तदुक्तौ सम्बन्धसामान्यवाचिका स्यात् तद्विशेषवाचिका वा सम्बन्धसामान्यं वदति वा सम्बन्धविशेषं वदति वा इति प्रश्नः नाद्यः नाम प्रथमः कल्पः नास्ति प्रथमः कल्पः कः सम्बन्धसामान्यं वदति इति तदुक्तौ प्रयोजनाभावः प्रयोजनं किमपि नास्ति सम्बन्धसामान्यं वदामश्चेत् किमपि प्रयोजनं न किमर्थं सर्वयौगिकशब्दानां केवलं सम्बन्धसामान्यं कः सम्बन्धः न ज्ञायते इदानीं द्वाभ्यां गम्यते चेत् तयोः सम्बन्धः कः इति ज्ञातव्यं पिता पुत्रभावः इत्यादिनं खलु
अग्रज अनुज भावः कः सम्बन्धः इति ज्ञातव्यं। केवलं सामान्यसम्बन्धः, केवलं तयोर्मध्ये सम्बन्धः, तयोर्मध्ये सम्बन्धः, अनयोर्मध्ये सम्बन्धः इत्युक्ते प्रयोजनं नास्ति। कः सम्बन्धः ज्ञायते चेत् खलु तदेव वदति प्रयोजनाभावात् किमपि प्रयोजनं न। सम्बन्धसामान्यम् उच्यते, किमपि प्रयोजनं न। सर्वयौगिकशब्दानां पर्यायतापत्तेः समानार्थकत्वं, पर्यायता नाम समानार्थकत्वं येषां सर्वयौगिकशब्दानां समाख्या, यौगिकशब्दः नाम समाख्या खलु यौगिकशब्दाः सर्वे यौगिकशब्दाः सम्बन्धसामान्यं वदन्ति इत्युक्ते किं जातं सर्वस्यापि सर्वस्यापि यौगिकशब्दस्य अर्थः कः सम्बन्धसामान्यं, सामान्यरूपेण सम्बन्धः, तर्हि पर्यायता एक एव अर्थः सम्बन्धसामान्यं खलु। तर्हि पर्यायत्वापत्तेः द्वितीये तर्हि प्रथमपक्षो नास्ति, प्रथमः कल्पः नास्ति खलु, सम्बन्धसामान्यं न वदति, तर्हि सम्बन्धविशेषं वदति वा न द्वितीयः। द्वितीये अवश्यं सम्बन्धिनौ वाच्यौ खलु, सम्बन्धिनौ कौ इति वक्तव्यं। सम्बन्धज्ञानार्थं किम् अपेक्षते, सम्बन्धिज्ञानम् अपेक्षते। अयं पिता अस्ति, अयं पुत्रः अस्ति इति ज्ञानम् अस्ति, तयोर्मध्ये कः सम्बन्धः इति ज्ञातुं शक्यते खलु। सम्बन्धिज्ञानं पूर्वम् अपेक्षते, अनन्तरं कयोर्मध्ये कः सम्बन्धः, पूर्वं पदार्थयोः ज्ञानम् अपेक्षितं खलु, तदेव अनन्तरमेव सम्बन्धः ज्ञातुं शक्यः। द्वितीये अवश्यं सम्बन्धिनौ वाच्यौ, तदन्तरेण सम्बन्धे विशेषः भावः। यदि अस्माभिः किं सम्बन्धसामान्यं न वक्तव्यं, विशेषः वक्तव्यः। विशेषकथनार्थं कस्य अपेक्षा अस्ति, पदार्थस्य अपेक्षा अस्ति, सम्बन्धिनः अपेक्षा अस्ति, सम्बद्धपदार्थस्य अपेक्षा अस्ति खलु, विशेषः भावः। तत्प्रतिपत्तिमन्तरेण तदप्रतीतेः कथमन्वयः, तत्प्रतिपत्तिम् अन्तरेण, अन्तरेण नाम विना, त्यक्त्वा, कं विना, सम्बन्धिज्ञानं विना सम्बन्धज्ञानं न भवति। तत्प्रतिपत्त्य तदप्रतिपत्तेः खलु, तस्य प्रतिपत्तिर्न भवति। प्रतिपत्तिर्नाम ज्ञानं, सम्बन्धिज्ञानं विना सम्बद्धज्ञानं न भवति, सम्बन्धज्ञानं न, सम्बन्धः न ज्ञायते। अतः च अवश्यं सम्बन्धिवाचकत्वं समाख्यायाः वक्तव्यम्। यदि सम्बन्धः वक्तव्यः तत्पूर्वं सम्बन्धी बोद्धव्यः, सम्बन्धिनः विषये वक्तव्यं, सम्बन्धी कः इति वक्तव्यं। तथा च न सम्बन्धवाचकत्वं, यदि सम्बद्धं पदार्थं वदति खलु, तदा किं वक्तव्यं, सम्बन्धबोधकत्वं न भवति। सम्बन्धिनं वदति तर्हि सम्बन्धः वक्तुं न शक्यते, एकः अर्थः वक्तव्यः खलु। सम्बन्धिप्रतिपत्त्या एव वाक्यार्थप्रतिपत्तिन्यायेन तत्प्रतिपत्तिसम्भवे तत्र शक्तिकल्पने गौरवात् गौरवं भवति। सम्बद्धपदार्थविषये ज्ञानं यच्छति, सम्बन्धविषयेपि ज्ञानं यच्छति, गौरवम्, अर्थद्वयं वक्तव्यं खलु। एकं गौरवम् इति जातं, कार्यद्वयं कर्तव्यम् इति गौरवम्। पूर्वं किम् आख्यातार्थनिरूपणसमये एकः न्यायः उक्तः, अनन्यलभ्यशब्दार्थः खलु। किम् आख्यातस्य अर्थः कः इत्युक्ते भावना इत्युक्तं, कर्ता किमर्थं नास्ति, अनन्यलभ्यशब्दार्थः इति न्यायेन सः कर्ता अन्यलभ्यः, अन्यलभ्यः नाम प्रमाणान्तरलभ्यः, अन्येन प्रमाणेन लभ्यते। केन प्रमाणेन, अर्थापत्या खलु, अर्थापत्तिप्रमाणगम्यः अस्ति कर्ता खलु। यतोहि भावना नाम किं, कृतिः, भावना नाम कृतिः, कृतिः अस्ति नाम कृतिः आत्मनिष्ठगुणः खलु, आत्मन्येव भवति। तर्हि आत्मा नास्ति चेत् कृतिः भवति वा, आत्मनः गुणः खलु। एतत् टेबल् नास्ति चेत् एतद् उपरि भवति वा, एतत् खलु न भवति। तर्हि आत्मा एव न स्यात् तर्हि आत्मगतगुणाः अपि न भवन्ति खलु, आत्मन्येव भवन्ति ते। कृतिर्नाम यत्नः खलु, आत्मन्येव भवति। तर्हि कृतिर् स्यात् नाम अवश्यं कर्ता स्यात्, कृतिमान् कर्ता खलु, अवश्यं कृतिरस्ति नाम कृतिमान् कर्ता अस्ति, तदाश्रीभूतः कर्ता अस्ति इति अन्यलभ्यः इत्युक्तं खलु। तद्वदेव अत्र स्वीक्रियते। किं, सम्बन्धिप्रतिपत्त्या,
सम्बन्धिनः यदा ज्ञानं भवति तदा एव वाक्यार्थप्रतिपत्तिन्यायेन तत्प्रतिपत्तिसम्भवे सम्बन्धस्य ज्ञानं भवति। यदि इदानीम् अयं पिता अयं पुत्रः इति ज्ञानं यदागतं तदा तयोर्मध्ये कः सम्बन्धः इति पुनः वक्तव्यं वा? खलु सम्बन्धिनः ज्ञानम् आगतम् अनन्तरं सम्बन्धः पृथक् वक्तव्यो वा? अपेक्षा नास्ति। अयं शिष्यः अयम् अध्यापकः इति ज्ञातं तर्हि तयोर्मध्ये कः सम्बन्धः इति पृथक् वक्तव्यं वा? नास्ति, अपेक्षा नास्ति खलु स्वतः ज्ञायते अर्थात् ज्ञायते। तदेव वदति तत्प्रतिपत्तिसम्भवे वाक्यार्थप्रतिपत्तिन्यायेन। वाक्यार्थः कथं ज्ञायते? वाक्यार्थः कथं ज्ञायते? यजेत इति शब्दस्य अर्थः कः? यजि कः अंशः अस्ति? धातुः तप्रत्ययः, तिप् प्रत्ययः तिङ् खलु तप्रत्ययः धातुः तप्रत्ययः प्रत्ययस्य अर्थः भावना खलु। अनन्तरं धात्वर्थः यागः। एतद् अर्थद्वयमेव आगतं। यजेत इत्यत्र अर्थद्वयमेव आगतं यागः भावना। अस्माभिः शाब्दबोधः कथम् उच्यते? यागानुकूला कृतिः यागानुकूला भावना यागजनिका भावना। जनकत्वांशः कथम् आगतः? संसर्गमर्यादया भासते इति खलु। तद्वदेव अत्रापि वाक्यार्थप्रतिपत्तिन्यायेन तत्प्रतिपत्तिसम्भवे ज्ञानिनः सम्बन्धिनः ज्ञानं भवति खलु। सम्बन्धस्य ज्ञानम् भवति प्रकारान्तरेण भवति। यतः तत्र शक्तिकल्पने गौरवं तत्र नाम सम्बन्धेपि शक्तिः इति कल्पने गौरवम्। एवं च किं जातं? यौगिकशब्दः सम्बन्धं न भवता उक्तं खलु। यौगिकशब्दः सम्बन्धं न द्रव्यं वदति। तत्र वार्तिकं प्रमाणं ग्रन्थकारेण यदुक्तं प्रमाणं किं ततः नोक्तं। प्रमाणं दीयते वार्तिकं किं? सर्वत्र यौगिकैः शब्दैः द्रव्यमेव अभिधीयते उच्यते। द्रव्यम् उच्यते। यौगिकः शब्दः द्रव्यं वदति। न हि सम्बन्धवाचित्वं सम्बन्धं न वदति। यौगिकः शब्दः सम्बन्धं न किमर्थम्? अतिगौरवा कारान्तरेण सम्बन्धोऽपि वक्तव्यः अयमपि वक्तव्यः सोऽपि वक्तव्यः इत्युक्ते कार्यद्वयं जातं खलु। गौरवं भवति अतः केवलं द्रव्यं वदति। तथा पुनः दृष्टान्तः दीयते कुत्र? पाकन्तु पचिरेवाह कर्तारं प्रत्ययोप्यकः पाकयुक्तः पुनः कर्ता वाच्यो नैकस्य कस्यचित्। समीचीनदृष्टान्तः। यथा यजेत इति मया दृष्टान्तः दत्तः दृष्टान्तः खलु। पाकन्तु पचिरेवाह पचि नाम यजिवत् खलु। यजि धातुः पचि धातुः पच् धातुः खलु। धात्वर्थः कः? पठनं पठ धातोः अर्थः कः? गम धातोः अर्थः कः? एवं पच धातोः अर्थः कः? पाकः। पाकन्तु पचिरेवाह धातुः पाकम् अर्थं ब्रूते पाकरूपम् अर्थं ब्रूते। कर्तारं प्रत्ययः ब्रूते अकः अक् प्रत्ययः नुल् प्रत्ययः किं वदति? कर्तारं वदति। पाकयुक्तः पुनः कर्ता पुनः पाकयुक्तः कर्ता पाकरूपार्थः गतः कर्ता इति अर्थः गतः खलु। पाकयुक्तः कर्ता इति तत्त्वांशः कथम् आगतः? कर्ता वाच्यः नैकस्य कस्यचित्। एतादृशः वाच्यः अर्थः कस्यापि अर्थो नास्ति नाम तद्बोधकपदं किमपि खलु। यागानुकूला भावना इत्यत्र अनुकूलत्वबोधकपदं नास्ति। किमपि कस्यापि पदस्य अर्थो वा? पदद्वयमेव अस्ति। यजि अस्ति तिप् अस्ति तावदेव तृतीयं पदं नास्ति। तद्वत् एवं पाचकः इत्यत्र तथा च समाख्या न सम्बन्धवाचिका दृढं क्रियते खलु। न पुनः उक्त्वा सम्बन्धं न वदति। होत्रचमसः इत्यादिका तु वैदिकी समाख्या निषादस्तपति शब्दवत् न षष्ठ्यर्थ सम्बन्धवाचिका। होत्रचमसः इति समाख्या अग्रे दीयते। जातं
मया किमर्थं कृतं ते आगताः इत्यतः आगमिष्यन्ति वा? तर्हि पाकं तु पचरेवाः कर्तारं प्रत्ययोप्यकः पाकयुक्तः पुनः कर्ता वाच्यो नैकस्य कस्यचित् इति उदाहरणं दत्तं। तर्हि समाख्या सम्बन्धं न वदति, स्थानं किं वदति, सम्बन्धं वदति। प्रत्यक्षेण ज्ञायते क्लुप्तः अस्ति अतः स्थानं प्रबलं समाख्या दुर्बला इति तावदलं। तदेव पुनः उच्यते। तावदलं। इदानीन्तनकाले पाठने सरला रीतिः इत्युक्ते पीपीटी रीतिः इति प्रसिद्धा अस्ति। तया रीत्या आचार्याः पाठयन्तः सन्ति। एवं वयं सर्वे तैः अन्वग्रहीषत। एवमेव श्वः अपि तेषां पाठः भवति। एवं श्वः प्रातः अनुसन्धानविभागाध्यक्षाः देवरामभट्टमहोदयाः प्रातः, सायङ्काले साहित्यविभागाध्यक्षाः रङ्गनाथन् आचार्याः च अत्र आगत्य अस्मान् अनुगृह्णन्ति। अतः सर्वे आगच्छन्तु। एवम् अद्य पाठोऽयं समीप्सति। धन्यवादाः। शान्तिमन्त्रेण समाप्तिमेति। ॐ असतो मा सद्गमय तमसो मा मृत्योर्मा अमृतङ्गमय। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। सर्वं यथा पूर्वं चायपानं बहिः। एवं श्वः प्रातः साक्षात् 8 वादने आरभ्यते। धन्यवादः।